Bande Guru Pada Dandam Bhakta Binda Samannitam Sri Chaitanya Prabhum Bande Nitta Nanda Sahoditam Sri Nanda Nandanang Bande Radhika Charno Dayam Gopijano Samayuktam Binda Banam Manoharam Vāñcha kalpataru vasya kipāsindhu bevacha Patitānaṁ pāvune bhavishnavibhyo namo namaha Mūkaṁ karoti vācālaṁ pangum laṁ haitagiram Yat kipātam ahangabandhi paramānandamādava Vrindāvitu siddhebhoi piyāvai kesavasacha Shna bhakti pade devi satva vattvai namo namah Narayana namaskritta naranchaiva narottamam Deving svarasvati vyasam tato jayo mudire Sankirtane krishna katho padeshe Gauriya patrasya prakasanecha Sadanurakta guru bhakti yukto Bhakti Pramodaksha Jagod Varunya Deyam Sada Paribhavagnam Abhishtaduham Tethas Padam Siva Virinchanatam Saranyam Vetatiham Panatapal Bhavad Diputam Bande Mahapurushate Charanarabindam Yat Pad Pallavanaka Chandamani Chataya Vispurajita-kimapikabhavadushvadarshi Purnanuragrasa-sagara-sara-murthi Saradhikamai-kada-kipa-karo Shri Krishna Chaitanya Prabhunitananda Siyadvaita-gadadhara-sivasadi Gaura-bhakta-binda Hare Krishna, Hare Krishna Krishna, Krishna, Hare, Hare, Hare Ram, Hare Ram, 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 Hare. Ajanulambita bhujo kanaka badato, sankitanai kapitaru gamala yutaksho. Visham varu dija varu yugadharma palo Bande yagat priya karu karuna bhataru Hare Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare Namami Gange Tava Padu Pankajam Sura Surair Bandito Dibbarupam Bhuktin Chamuktin Jadada Sinitam Bhavan Rupen Sadanaranam Ganga Taranga Ramaniya Jata Kalapam Gauri Nirantara Bhivushi Tobam Bhagam Narayano Priyamananga Madapaharam Varanasi Purapati Bhajavishanatham Vagi Shajasya Badane Lakshmi Rajasya Bhakshashi Yasya Sthidaya Sambhi Tvam Nishinga Maham Bhaji Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare
Sri Gita Dhyanam Om Parthayo Pratibodhitam Bhagavata Narayanena Swayam Vyasena Gratitam Punar Munina Madhyam Mahabharatam Adyaitam Vritavarshinam Bhagavati Ashtadashadhyayinim Ambostam Anushandadhami Bhagavad Gita Bhavet Beshinim Namostu Te Vyaso Vishalabuddhe Pullarabindayato Patranetra Jena Tvaya Bharata Tailapurnaha Prajolito Jnanamayaha Pradipaha Prapanno Pariyatayo Tatro Vetraikapanaye Jnano Mudrayo Krishnayo Gita Amrita Duhe Namaha Sarvopo Nishadu Gabu Dogdha Gopala Nandanaha Partho Vatsaha Sudhir Bhaktya Dugdham Gritamritam Mahat Vasudeva Sutam Devam Kangso Chanuramardanam Devaki Paramanandam Krishnam Bande Yagad Gurum Bhishmo Drono Tata Jayadrata Yala Gandharu Nilotpala Shallog Grahovati Kripena Bahani Karneno Vilakula Ashottamo Bikirno Ghoro Makara Duryodhanavartini Shottirna Khalu Pandavai Rano Nadi Kaivartakaha Kishavaha Parasaryo Vachaha Sarojo Mamalam Gitartho Gandhotkatam Nanakhyanoko Kisharam Hari Katha Sambodhana Bodhitam Parasaryo Vachaha Sarojo Mamalam Gitartho Gandhotkatam Nanakhyano ko kesharam hari katha sambo dhanabodhitam loke sajjano shatopadai raho raha pepiyamanam muda bhuyad bharatopankajam kalimala pradhansi na sriyase Mukam karoti vachalam pangum langayati girim Yat kripa tamaham bandhi paramananda madhavam Shantakaram bhajagasayanam Padvanabham suresham Vishadharam gaganasadrisham Megobharnam subhangam Lakshmikantam kamalanayanam Yogi bhir dhyanagamyam Bande vishnum bhavabhayaharam Sarvalokaikonatham Yang Brahma Varunendaruddhamarataha Stunbanti Dibvaistavair Vedai Shvangapadakramo Panishadair Gayanti Yang Samagaha Dhenavasthita Tadgati Namanasa Prasvanti Yang Yogina Yasyantam Naviduhu Sura Suragana Devayatasmai Namaha Sri Sri Gita Mahatmam Gita Sastramidam Punnam Ya Patit Prayatoho Pumano Vishnoho Padam Abapnoti Bhayo Sokadi Varjitaha Gita Dhyana Silasyo Pranayama Parasacha Naivo Santihi Papani Purvajanma Kritanicha
मलो निर्मोचनम पुंसाम जलस्नानम दिने दिने शकित गीतांबसी स्नानम संसारु मलनाशनम गीता सुगीता कर्तव्या किमन्नै शास्त्रविस्तरै या स्वयं पद्मनाभसु मुखो पद्माद् विनिश्रिता भारतामृतो सर्वस्यम विष्णुर्भक्तात् विनिश्रितं गीता गंगोदकं पीत्वा पुनर्जन्मो न विद्वते सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीरभोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रो गीता मेको देवो देवकी पुत्र एव एको मंत्रहस्तस्य नामानि जानी कर्माप्येकं तस्यो देवस्य सेवा एकं शास्त्रं देवकी पुत्र गीतं एकं शास्त्रं देवकी पुत्र गीतं एको देवो देवकी पुत्र एव एको मंत्रहस्तस्य नामानि जानी कर्माप्येकं तस्यो देवस्य सेवा तमेव माता च पिता तमेव तमेव बंधुश्च सखा तमेव तमेव विद्यां द्रविणं तमेव तमेव सर्वं मम देव देव तमेव माता च पिता तमेव तमेव बंधुश्च सखा तमेव तमेव विद्वां द्रविणं तमेव तमेव सर्वं मम देव देव गंगा गीता च सावित्री सीता सत्ता पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्रचिदानन्द्या भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्तार्थो ज्ञानमञ्जरी गंगा गीता च सावित्री सीता सत्ता पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्रचिदानन्द्या भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्यार्थो ज्ञानमञ्जरी गंगा गीता च सावित्री सीता सत्या पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्रचिदानन्दा भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्यार्थो ज्ञानमञ्जरी अथो श्रीमद्भगवद्गीतासु उपनिषत्सु प्रथमोऽध्यायः प्रारम्भः अर्जुनो विषादयोगो धृतराष्ट्रो वाच धर्मक्षेत्रे कुरुक्षेत्रे समो वेता जुजुत्सवः मामकः पाण्डवाश्चैव किं कुर्वोत धनञ्जयो संजय उवाच दृष्ट्वा तु पाण्डवानेकं बूढं दुर्योधनहस्तदा आचार्यम् उपसंयम्य राजावचनम् अबुवृत् पश्यैत्वं पाण्डुपुत्राणाम् आचार्यो महतीं च मुं बूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्रो शुरा महेश्वासा भीमार्जुन समायुधि जुजुधानो विराटस्य द्रुपदस्य महारथः धृष्टो केतुश्चिकीतानः काशीराजश्च बिर्जवान् पुरुजीत कुंती भोजस्य सैवश्च नरपुंगवः जुधामन्नश्च विक्रांतो उत्तमौजाश्च वीरजवान् सौभद्रो द्रौपद्याश्च सर्वो एव महारथः अस्माकं तु विशिष्टाजे तान् निबोधो द्विजोत्तमो
नायका ममो सैन्यस्य संज्ञार्थं तानो बब्रिमेते भवानो भीष्मस्य कर्णस्य कृपस्य स्मृतिंजयः अश्वत्थमाभिकर्णस्य सोमो दत्तिस्तथैव च अन्ये च बहवः सूरा मदर्थे त्यक्तजीवितः नानाशस्त्रपहारणः सर्वे युद्धो विशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदं एतेषां बलं भीमाभिरक्षितं अयोनेषु च सर्वेषु यथाभागम् अवस्थितः भीष्मो मेवाभिरक्षन्तु भवन्तो सर्व एव हि तस्यो संजयनो हर्षं कुरु विद्धः पितामह सिंहनादं विनोदच्चै संख्यं दद्मो प्रतापवान् ततः संख्याश्च वीर्यश्च प्रणवानुकगोमुखः सहसैवाभ्यो हन्यन्तो स शब्दोस्तुमुलो अभवत् ततो सेतुर्हयुक्ते महती स्वानंदे स्थितौ माधवः पांडवश्चैव दद्मौ शंखौ प्रददमतु पांचजन्म ऋषिकेशो देवदत्तं धनंजयः पौंड्रं दद्मौ महासंख्यं भीमकर्मा बृकोदरः अनंत विजयं राजा कुंती पुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषो मणिपुष्पकौ काश्यस्य परमेश्वासः श्रीखंडी च महारथः धृष्टद्युम्नो विराटस्य सात्त्विकश्चापराजितः द्रुपदो द्रौपद्याश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु संख्यानु दद्मु पृथक् पृथक् सघोषो धार्तो राष्ट्रानां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव स्तुमुलो व्यानुनादयन् अथो व्यवस्थितानो दृष्ट्वा धातो राष्ट्रानु कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्दम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदं माहो महीपते अथो व्यवस्थितानो दृष्ट्वा धातो राष्ट्रानु कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्दम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदं आहु महीपते से अर्जुन वाच सेनयोरुभयोर्मध्ये रथं स्थापयो मेऽच्युत यावत् एतानो निरीक्षे अहं यद्धु कामानो अवस्थितानो क्वैर्मया सहो यद्यव्यम् अस्मिनो रणसमुद्यमे जोत्सो मानानो अवेक्षे अहम् य एते अत्रो समागतः धार्तो राष्ट्रस्य दुर्बुद्धेर् युद्धे प्रिय चिकित्सवः संजय उवाच एवम् उक्तो ऋषिकेशो गुडाकेशेन भारतो सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणो प्रमुखतः सर्वेषाञ्च महीक्षितम् उवाचो पार्थो पश्वेतानो समुभितानो कुरुण इति तत्र अपश्यत् स्थितान् पार्थः पितृणाथो पिता महानो आचार्यानो मातुलानो भातृनो पुत्रानो पौत्रानो सखींस्तथा शशुराणो सुहृदश्चैव सेनयोरुभयोरपि तानो समीक्षो
शाकुंतेयः सर्वानु बंधुनो अवस्थितानो कृपया परयाविष्टो विशीदंत निदम अवब्रीत तानो समीक्षो शाकुंतेयः सर्वानु बंधुनो अवस्थितानो कृपया परयाविष्टो विशीदंत निदम अवब्रीत से अर्जुन वाच दृष्टेमं सज्जनं कृष्णो जुजुस्सुं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुष्वति बेपोथुश्च शरीरे मे रोम हर्षश्च जायते गांडीवं संसति हस्तात् त्वकोच्चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमोतीवो च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा सज्जनमाहवे न कांखे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविंदो किं भोगैर् जीवितेन वा येषाम् अर्थे कांक्षितं नो राज्यं भोगः सुखानि च त इमे अवस्थिता युद्धे प्राणंस्तक्ता धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहः मातुलः ससुरः पौत्रः शाल्यः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि भ्रातो योऽपि मधुसूदनो अपि त्रैलोक्यो राजस्य हेतः किं नु मयि कृते एतानो न हन्तुमिच्छामि घ्नातो योऽपि मधुसूदनो अपि त्रैलोक्यो राजस्य हेतः किं नु मयि कृते निहत्तो धातो राष्ट्रानो न का प्रीतिः सात् जनार्दनो पापो मेवाश्रयेत् अस्मानो हत्वैतानु अततायिनः तस्मात् नार्हा वयं हन्तुं धातु राष्ट्रानो सबान्धवानो सज्जनं हि कथं हत्वा सुखिनः स्वां माधव यद्यपि एते न पश्यन्ति लोभो अपहृतो चेतसः कुलक्षयकृतं दोषं मित्तद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापाद् अस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दनो कुलक्षये प्रणश्यन्ति कुलो धर्मः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो अभिभवति उतो अधर्माभिभवात् कृष्णो प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्षेयो जयते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हि येषां लुप्तो पिण्डोदकक्रियः दोषैरेतै कुलज्ञानं वर्णशङ्करकारकैः उत्साद्दन्ते याति धर्मः कुलो धर्माश्च शाश्वतः उत्सन्नो कुलो धर्मानां मनुष्यानां जनार्दनो नरके अनियतं वासो भवति इति अनुशुश्रुम अहोबतो महत्पापं कर्तुं व्यवोषिता वयं यद्राज्यो सुखलोभेन हन्तुं सज्जनमुद्धता यदि माम् अप्रतिकारम् अशस्त्रं शस्त्रपाणयोः धार्तो राष्ट्रारणे हन्नुः स्तन्मे क्षमतरं भवेत् सञ्जय उवाच एवम् उक्त्वा अर्जुनः शङ्खे रथोपस्थो उपाविशत्
विसृज्यो ससरम चापम शोको संविघ्नो मानसः ओम तत्सत इति श्रीमद्भगवद गीतासु उपनिषत्सु ब्रह्मो विद्वायम् योगो शास्त्रे श्रीकृष्णार्जुन संवादे अर्जुनो विषाद योगो नामो प्रथमो अध्यायः समाप्तः। अथो श्रीमद्भगवद गीतासु उपनिषत्सु द्वितीयो अध्यायः प्रारम्भः। सांख्यो योगः संजयोवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाक्युलेक्षणम् विशिदन्तमिदं वाक्यम् उवाचो मधुसूदनः। श्री भगवान् उवाच कुतस्त्वा कस्मलमिदं विषमे समुपस्थितम् अनार्ज्यो जुष्टम् असर्ग्यम् अकीर्तिकरमर्जुन क्लैव्यं मास्मोगमः पार्थो नैतत्स्त्वयि उपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। श्री अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदनो इषुभिः प्रतिजत्स्वामी पूजार्हा वरिषूदनो गुरुण हत्वा हि महानुभावानो श्रेयो भक्तुं भक्ष्यम् अपिह लोके हत्वार्थो कामांस्तु गुरुर्निहैव भुञ्जीयो भोगानो रुधिरो प्रदिग्धानो न चैतद्विद्मः कतोरन्न गरीयो यद्वा जयेम यदि वा नो जयेयुः जानेव हत्वा न जिजीविषामो स्ते अवस्थितः प्रमुखे धार्तराष्ट्रः कार्पण्यो दोषोऽपोहतो स्वभावः प्रेक्ष्यामि त्वं धर्मो संमूढचेतः यश्रेयः सत्निश्चितं ब्रूहि तन्मे शिष्योस्ते अहं स्वाधीमं त्वं प्रपण्यम् न हि प्रपस्वामि ममापनुद्वच्छोकम् न हि प्रपस्वामि ममापनुद्वच्छोकम् मुच्छोषणम् इन्द्रियाणाम् अवाप्यो भूमावोसपत्नमिद्धं राज्यं सुराणाम् ओपि चाधिपत्यम्। संजय उवाच एवम् उक्त्वा ऋषिकेशं गुडाकेशः परन्तप न जत्सो इति गोविन्दम् उक्त्वा तूषीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवान् उवाच अस्वच्छान्वस्वच्छस्त्वं प्रज्ञावादांश्च भाससे गतासूनो गतासूंश्च नानु सचन्ति पण्डितः न तु एवाहं यातु नासं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरपाप्तिर्धीरस्तत्रो न मुह्यति मात्रा स्पर्शस्तु कन्तेयो शीतोष्णसुखदुःखदः आगमापायीणो अनित्वांस्तां तितिक्षोश्च भारत मात्रा स्पर्शास्तु कन्तेयो शीतोष्णसुखदुःखदः आगमापायीणो
अनित्वहास्त्वाम तितिक्षस्य भारतो यं हि न व्याथयन्ते ते पुरुषं पुरुषर्षभ शमो दुःखशूकं धीरं सो अमृतत्वाय कल्पते नाशतो विद्यते भावो नाभावो विद्यते शतः उभयोरपि दृष्ट्वान्तस्तु अनयोस्तत्तदर्शिभिः अविनाशी तु तद्विद्धि येनो सर्वमिदं ततं विनाशम् अव्ययस्वास्यो न कश्चित् कर्तुमर्हसि कर्तुम् अविनाशी तु तद्विद्धि येनो सर्वमिदं ततं विनाशम् अव्ययस्वास्यो न कश्चित् कर्तुमर्हति अन्तोऽन्त इमे देहा नित्यशोक्तः शरीरिणः अनाशीन प्रमेयस्य तस्माद्युद्धस्य भारतो य एनं वेत्ति हन्तारं यश्चैनं मन्नति हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्नते न जयते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शश्वतो अयं पुराणो न हन्नते हन्नमाने शरीरे वेदा विनाशीनं नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थो कङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहायो नवानि गृह्णाति नरोऽपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति अपो न शोषयति मारुतः अच्छेद्यो अयम् अदाज्यो अयम् अक्लेद्यो अश्यस्य एव च नित्यः सर्वो गतः स्थानो रचलो अयम् सनातनः अव्याक्तो अयम् अचिन्तो अयम् अविकार्यो अयमुच्यते तस्मादेवं विदित्वैनं नानु शोचितुमर्हसि अथोच्चैनं नित्यजातम् नित्यं वा मन्नसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि यातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्यार्थे न त्वं शोचितुमर्हसि अव्याक्तादीनि भूतानि व्यक्तो मध्यानि भारत अव्यक्तो निधनान्येव तत्रोका परिवेदना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैन्यमन्यः शृणोति श्रुत्यापि एनं वेदो नश्चैव कश्चित् देही नित्यम् अवद्वो अयम् देहे सर्वस्यो भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सधर्मम् ओपि चावेक्षो न विकम्पितुमर्हसि धर्माद्धि युद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छा चोपपन्नं सर्गदारम् अपावृतं सुखिणः क्षत्रियः पार्थो लभन्ते युद्धमिदृशम् अथोचेत् त्वम् इमं धर्मं सङ्ग्रामं न करिष्यसि ततो स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अथोचेत् त्वम् इमं धर्मं संग्रामं न करिष्यसि ततो स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि
अकीर्तिंचापि भूतानि कथयिष्यन्ति ते अव्ययम् संभावितस्य चाकीर्तिर्मरणाद् अतिरिच्यते भयादरणात् उपरतं मंसन्ति त्वं महारथः येषां च त्वं बहुमतो भूत्वा यस्सि लाघवम् अब्बाच्यो वादंश्चो बहुनो वदिष्यन्ति तवाहितः निन्दन्तहस्तवो शामर्थं ततो दुःखतरं नु किं हतो वा प्राप्सोऽसि सर्गं जित्वा वा भक्ष्यसे महिं तस्मात् उत्तिष्ठ कुन्तेयो युद्धायो कृतनिश्चयोः सुखो दुःखे शमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धायो जुज्जस्व नैवं पापम् अवाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धि बुद्धिजोगे तु इमं शृणु एषा ते अभिहिता सांख्ये बुद्धिर्जोगे तु इमं शृणु एषा ते अभिहिता सांख्ये बुद्धिर्योगे तु इमं शृणु बुद्ध्या युक्तो यया पार्थो कर्मबन्धं प्रहस्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे तु इमं शृणु बुद्ध्या युक्तो यया पार्थो कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्याब्बयो न विद्वते सल्पम् ओपि अस्य धर्मस्य त्रयते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दनो बहुशाखा हि अनन्ताश्च बुद्धयो अव्यवसायिनम् जमीमं पुष्पितं वाचं प्रवदन्ति अविपश्चितः वेदो वादुरतः पार्थो नान्यदस्ति इति वादिनः कामात्मनः सर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैसर्जगतिं पति भोगैसर्जप्रसक्त्यानां तयापो हतोचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यो विषया वेदा निस्त्रैगुण्यो भवार्जुनो निर्द्वन्द्वो नित्यो सत्त्वस्थो निर्जोगो क्षेम आत्मवानो जावानर्थो उदोपाने सर्वतः संप्लुतोदकी तावानो सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्माण्ये बाधिकारास्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूमास्ते सङ्गोऽस्तु अकर्मणि योगस्थः कुरु कर्माणि संयम त्यक्ता धनञ्जयो सिद्धि असिद्धो समो भूत्वा समत्वं योग उच्यते दूरेण हि अवरं कर्म बुद्धि योगाद् धनञ्जयो बुद्ध्यौ शरणमिच्छ कृपणः फलहेतवः बुद्धियुक्तो जहाति हो उभे सुकृत दुष्कृते तस्माद् योगायो जुज्जस्य योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मुनीषिणः जन्मबन्धो विनिर्मुक्तः पदं गच्छन्ति अनामयं जदाति मोहकलिलं बुद्धिर्व्यतीतरिष्यति जदाति मोहकलिलं बुद्धिर्व्यतीतरिष्यति तदा गन्तासि निर्वेदम् श्रुतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्याते यदा स्थास्यति निश्चला
समाधौ अचला बुद्धि स्तदा योगम अवाप्सी। श्री अर्जुन वाच स्थितो प्रज्ञस्य का भाषा समाधिस्तस्सो केशवो स्थितोधि किम प्रभाषेत किमासित ब्रजत किम। श्री भगवान वाच प्रजोहाति यदा कामानो सर्वानुपर्थो मनोगतानो आत्मन्नेवात्मना तुष्टः स्थितो प्रज्ञस्तदुच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृह वितराग भय क्रोधः स्थितोधीर्मुनिरुच्यते। या सर्वत्राननाभिस्नेह तत्तत् प्राप्यो शुभाशुभम् नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्रान्नभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्रान् अभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरति चायं कुर्मो अंगान्येव सर्वशः इन्द्रियान्येन्द्रियार्थेभ्यो तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्वदेहिनः रसो वर्यं रसोपास्यो परम दृष्ट्वा निवर्तते। जततो हि योऽपि कुन्तेयो पुरुषस्य विपश्चितः इन्द्रियानि प्रमाथिनि हरन्ति प्रसवं मनः तानि सर्वाणि संयमो युक्तो असि अशीतमत्परः। वशे हि यस्येन्द्रियाणि तस्यो प्रज्ञा प्रतिष्ठिता। धयतो विषयाण पुंसः संगस्तेषु उपजायते संज्ञात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सन्मोहो सन्मोहात् स्थितिविभ्रमः स्थितिविभ्रंश बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सन्मोहो सन्मोहात् स्थितिविभ्रमः स्मृतिभंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागोद्देशो वियुक्तैस्तु विषयान् इन्द्रियश्चरन् आत्मोवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरसो उपजायते प्रसन्नचेतस हि आशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तोश्च कुतः सुखम्। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च अभावयतः शान्ति रसान्तोश्च कुतः सुखम्। इन्द्रियाणां हि चरतां जन्मनु अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाभोमिवाम्बसि। तस्माद् यस्सो महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः स्तस्य प्रज्ञा प्रतिष्ठिता। यानि सा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सनिशा पश्यतो मुने। आपूर्यमानम् अचल प्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे
शांतिम अपनोति न काम कामी विहायो कामानो यः सर्वानो पुमांश्चरति निस्पृह निर्ममो निरहंकारः शांतिम अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्पो विमुह्यति स्थित्यास्याम अंतकाले योपि ब्रह्मो निर्वाणं मृच्छति ओम तत्सत् इति श्रीमद्भगवद् गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे शांको योग नाम द्वितीयो अध्यायः समाप्तः। अथो श्रीमद्भगवद्गीतासु उपनिषत्सु तृतीयो अध्यायः प्रारम्भः। कर्मो योगः श्री अर्जुन उवाच जायसि चेत् कर्मणः हस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। जायसि चेत् कर्मणः हस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। वैमिश्रेण्येव वाक्येन बुद्धिं मोहयसीव मे तदेकं वदो निश्चित्तो येनो श्रेयो अहम् आप्नुयाम्। श्री भगवान वाच लोके यस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन संख्यानां कर्मयोगेन योगिनां। न कर्मणां मनारम्भ्यात् निष्कर्मं पुरुषमश्नुते न च संन्यासनाद्देव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि यातु तिष्ठति अकर्मकृत् कार्यते हि अवसः कर्म सर्वः प्रकृतिजैगुणै। कर्मेन्द्रियाणि संयम्मो य आस्ते मनसा स्मरन् इन्द्रियार्थानुविमूरात्मा मिथ्याचारः स उच्यते। यस्तु इन्द्रियाणि मनसा नियम्यारभति अर्जुनो कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मो जायो हि अकर्मण शरीरो यत्रापि च ते न प्रसिद्धेद् अकर्मणः। यज्ञार्थात् कर्मणो अन्यत्र लोको अयम् कर्मबन्धनः तदर्थं कर्म कुन्तेयो मुक्तसङ्गः समाचर। सहो यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्धमेश वो अस्तु इष्टकामधूक्। देवानो भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ। इष्टानो भोगानो हि वो देवा दश्यन्ते योग्यो भावितः त्वैर्दत्यानो अप्रदायैभ्यो यो भुङ्क्ते स्तेन एव स। योग्योसृष्टासीनः सन्तो मुच्यन्ते सर्वकिल्विश्वै भुञ्जन्ते ते तु अघं पापा ये पचन्ति आत्मकारणात्। अन्यात् भवन्ति भूतानि पज्जन्यात् अन्नसंभवः यज्ञात् भवति पज्जन्यो यज्ञः कर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं एवं प्रवर्तितं चक्रं नानुवर्तयतिहोय। अघायुरिन्द्रिया रामो मोघं पार्थो सजीवति यस्तु आत्मोरतिरेव
सद आत्मतृप्तश्च मानवः आत्मन्येव च संतुष्टहस्तस्य कार्यं न विद्वते नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थो व्यपाश्रयः तस्मात् अशक्तः सततं कार्यं कर्म समाचरो अशक्तो हि आचरण कर्म परमाप्नोति पुरुषः कर्मन्नैव हि संसिद्धिम् आस्थिता जनकादयोः लोको संग्रहमेवापि संपश्यन् कर्तुमर्हसि यद्यद् आचरति श्रेष्ठः स्तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चनो नानाव्याप्तम् अवाप्तव्यं वर्त्म एव च कर्मणि यदि हि अहम् न वर्तेयम् यातु कर्माणि अतन्द्रितः ममो वत्मानुवर्तन्ते मनुष्यः पार्थो सर्वशः उत्सीदे शुरिमे लोका न कुर्यात् कर्म चेदहम् शङ्करस्य च कर्ता शाम् उपोहन्यामि महाप्रजः सक्तः कर्मणि अविद्यांशो यथा कुर्वन्ति भारतो कुर्यात् विद्यांस्तथा शक्तो चिकित्सुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेद् अज्ञानं कर्मसङ्गिनं जोषयेत् सर्वकर्माणि विद्यां युक्तः समाचरन् प्रकृतिः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूरात्मा कर्ता अहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्तो इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढः सज्जन्ति गुणकर्मसु तानो अकृष्णो विदमन्दानो कृष्णो वित्नो विचालयेत् मयि सर्वाणि कर्माणि संन्यास्याद्धात्वचेतसा निरासिर्निर्ममो भूत्वा युद्धस्य विगतो यरः जे मे मतमिदं नित्यम् अनुत्तिष्ठन्ति मानवः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः जे तु एतत् अभ्योऽसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानो विमूढांस्तानो विद्धि नष्टानो अचेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं जान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्वार्थे रागो देशौ व्यवस्थितौ तयोर्न वसमागच्छेत् तौ हि असो परिपन्थिनौ श्रेयानो स्वधर्मो विगुणः परधर्मात् सनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह से अर्जुनवाच अथो केन प्रयुक्त्वयं पापं चरति पुरुषः अनिच्छन्नोऽपि वार्षेयो बलादिव नियोजितः श्री भगवान वाच कामो एष क्रोधो एष रजोगुणो समुद्भवः महाशनो महापाप्मा विद्धि एनम् इहो वैरिणम् धूमेना ब्रियते बन्हेर यथादर्शो मलेन च यथोल्वेन आवृतो गर्वः तथा तेनेदम् आवृतं ज्ञानम् एतेन ज्ञानेन नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण अनलेन च
इंद्रियाणि मनोबुद्धि रसाधिष्ठानमुच्यते एतैर्विमोहयति एष ज्ञानम् आवृत्त देहिनां तस्मात् त्वम् इन्द्रियाणि आदौ नियमो भरतर्षभ पापमानं प्रजोहि हि एनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परान्याहु इन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिः परतस्तु स इन्द्रियाणि परान्याहु रीन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिः परतस्तु स एवं बुद्धिः परं बुद्ध्वा संस्थव्यात्मनमात्मना जहि शत्रुं महावाहो कामरूपं दुरासदम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मो विद्वायं योगो शास्ते श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीय अध्यायः समाप्तः। अथो श्रीमद्भगवद्गीतासु उपनिषत्सु चतुर्थोऽध्यायः प्रारम्भः। ज्ञानो कर्मो संन्यासयोगः। श्रीभगवानुवाच इमं विवत्सति योगं प्रक्तोवान् अहम् अव्ययं विवत्सान् मनवे प्राहो मनोरिक्षाकवे अवब्रीत् एवं परंपरा प्राप्तमीमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परन्तप स एवायं मया ते अद्यो योगः प्रोक्तः पुरातनः। भक्तो योऽसि मे सखा चेति रहस्यं हि एतत् उत्तमम्। श्री अर्जुनवाच अपरं भवतु जन्म परं जन्म विवत्सतः कथम् एतत् विजानीयां तमादौ प्रक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तवोचार्जुन तानि अहं वेदो सर्वाणि न त्वं वेत्थो परन्तप। अजो योऽपि सन् अव्ययात्मा भूतानां ईश्वरो योऽपि सन् प्रकृतिं स्वम् अधिष्ठायो सम्भवामि आत्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारतो अभूत्वानमधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मो संस्थापनार्थायो संभवामि युगे युगे। परित्राणायो साधूनां विनाशाय च दुष्कृताम् धर्मो संस्थापनार्थायो संभवामि युगे युगे। यदा यदा हि धर्मस्य ग्लानिर्भवति भारतो अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मो संस्थापनार्थाय संभवामि युगे युगे। जन्मकर्म च मे दिव्यम् एवं जो वेत्ति तत्ततः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वितोरागभयक्रोधा मनमया माम् उपाश्रितः बहवो ज्ञान तपसा पूता मद्भावमागतः। वितरागभयक्रोधा मनमया माम् उपाश्रितः बहवो ज्ञान तपसा पूता मद्भावमागतः। जे यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। ममो वत्मानुवर्तन्ते मनुष्यः पार्थो सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवतः।
क्षिप्रम हि मनुषे लोके सिद्धिर भवति कर्मजा कांखंतः कर्मणां कांखंतः कर्मणां सिद्धिं जजन्तो इहो देवतः क्षिप्रम हि मनुषे लोके सिद्धिर भवति कर्मजा चातुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्यो कर्तारमोपि माम विद्धि अकर्तरम अव्ययम् न मं कर्माणि लिप्पन्ति न मे कर्म फले स्पृहा इति मां जो अभिजानाति कर्मभिर्न सबद्धति एवं ज्ञात्वा कृतं कर्म पूर्वैरोऽपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वोत्तरं कृतं किं कर्म किम् अकरमेति कवयोऽपि अत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्षसि अशुभात् कर्मणो हि अपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मणि अकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमानो मनुष्येषु स युक्तः कृष्ण कर्म कृत् यस्सो सर्वेशमारम्भः कामो संकल्प विवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहु पंडितं बुधा त्यक्त्वा कर्म फलासंज्ञं नित्तो तिप्तो निराश्रयोः कर्मणि अभिप्रवृत्तयोऽपि नैव किञ्चित् करोति स निराशीर्यतोश्चित्तात्मा त्यक्तो सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्विषं निराशीर्यतोश्चित्तात्मा त्यक्तो सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्विषं यदृच्छाल्लाभो सन्तुष्टो द्वन्द्वातीत विमत्सरः समः सिद्धौ असिद्धौ च कृत्वापि न निबध्यते गतो संगस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरतः कर्म समग्रं प्रविलीयते गतो गतो संगस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महोवीर् ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरियज्ञं योगिनः पर्युपासते ब्रह्माग्नौ अपरियज्ञं यज्ञेनैवोपयुहति श्रोत्रादीनि इन्द्रियाणि अन्ये संयमाग्निषु जुहति शब्दादीन विषयान् अन्य इन्द्रियाग्निषु जुहति सर्वाणि इन्द्रियकर्माणि प्राणो कर्माणि चापरे आत्मो संयमयोगाग्नौ जुहोति ज्ञानदीपिते सर्वाणि इन्द्रियकर्माणि सर्वाणि इन्द्रियकर्माणि प्राणो कर्माणि चापरे आत्मो संयमो योगाग्नौ जुहति ज्ञानोदीपिते द्रव्यो यज्ञस्तपो यज्ञा योगो यज्ञस्तथा परे श्राद्धायो ज्ञानो यज्ञाश्च यतयोः संश्रितवतः अपाने जुहति प्राणं प्राणे अपानं तथा परे प्राणाप्राणो गतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः
प्राणानो प्राणेषु जुहति सर्वे ओपि एते यज्ञो विदो यज्ञो क्षपित कलमसः यज्ञो शिष्टामृतो भुजो यान्ति ब्रह्म सनातनम् नायं लोको अस्ति अयज्ञस्य कुतो अन्यः कुरुषत्तम यज्ञोशिष्टामृतो भुजो जान्ति ब्रह्म सनातनम् नायं लोको अस्ति अयज्ञस्य कुतो अन्यः कुरुषत्तम एवं बहुविध यज्ञा वितता ब्रह्मणो मुखे कर्मजान विद्धितानो सर्वान्येवं ज्ञात्वा विमोक्षसे एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान विद्धितान सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयानो द्रव्यमयाज्ञाज ज्ञानयज्ञः परन्तपो सर्वं कर्माखिलं पार्थो ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदीक्षन्ति ते ज्ञानं ज्ञानेनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोहयमेवं जाश्यसि पाण्डवो येन भूतानि अशेषेण द्रक्षसि आत्मनि अथो मयि अपि चेद् असि पापेभ्यो सर्वेभ्यो पापकृतं सर्वं ज्ञानोप्लवेन्नैव व्रजीनं सन्तरिष्यसि यथै धांसि समिद्धो अग्निर्भस्मस्वात् कुरुते अर्जुन यथै धांसि समिद्धो अग्निर्भस्मस्वात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मस्वात् कुरुते तथा नहि ज्ञानेन सदीशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मने विन्दति नहि ज्ञानेन सदीशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मने विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संजितेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति अज्ञश्चाश्रद्दधानस्य संशयात्मा विनश्वति नायं लोक अस्ति न परो न सुखं संशयात्मनः अज्ञश्चाश्रद्दधानस्य संशयात्मा विनश्वति नायं लोक अस्ति न परो न सुखं संशयात्मनः योगो सन्न्यस्तो कर्माणं ज्ञानो संच्छिन्नो संशयम् आत्मोबन्तं न कर्माणि निबध्नन्ति धनञ्जयो योगो सन्न्यस्तो कर्माणं ज्ञानो संच्छिन्नो संशयम् आत्मोबन्तं न कर्माणि निबध्नन्ति धनञ्जयो तस्माद् अज्ञानो संभूतं हृत्स्थं ज्ञानासीनात्मना छित्त्वैनं संशयं योगम् अतिष्ठो उत्तिष्ठो भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्वायं योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानो कर्म संन्यास योगो नामो चतुर्थो अध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु पञ्चमोऽध्यायः कर्म संन्यास योगः श्री अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्जोगञ्च संससि यच्छ्रेयो एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्री अर्जुन उवाच
sannyasam karmanam krishna punar yogancha sansasi jachreyo etayorekam tanme bruhi sunischitam si bhagavan vacha sannyasah karma yogascha nisriyaso karau ubhau tayastu karma sannyasat karma yoga visishvati geyah sa nitya sannyasi yona deshtina kankati nirdondo hi mahavaho sukham bandhat pramuchyate shankho yoga prithagvalaha pravadanti na panditaha shankho yoga prithagvalaha pravadanti na panditaha ekam opi asthitaha sammag ubhayor bindati phalam yat shankhai prapate sthanam tat yogairopi gammate ekam shankhancha yogancha yah pashyati sapashyati sannyasastu mahabaho dukkham aptum ayogatah yogo yukto munir brahma nachirena adhigacchati sannyasastu mahabaho dukkham aptum ayogatah yogo yukto munir brahma nachirena adhigacchati yogo yukto vishuddhatma vijitatma jitendriyah sarvo bhutatmo bhutatma kurvanna pinalippate yogo yukto vishuddhatma vijitatma jitendriyah sarvo bhutatmo bhutatma kurvanna pinalippate naivo kinchit karomiti yukto manneto tattvavit pashyan sennan sprishan jinghan asnan gachan snapan sasan pralapan visrijjan grinnan unnishan nimishan api indriyani indriyartheshu vartanta iti dharayan brahmannadhaya karmani sangyam tyaktva karoti yah lippati na sa papena paddapatra mivambasa brahmanyadhayo karmani sangyam tyaktva karoti yah lippati na sa papena padmo patra mivambasa kaina manasa buddha kevalairindriyairopi yoginah karma kurvanti sangyam tyaktva atmo shuddhaye yuktah karma phalam tyaktva shantim apnoti nashtikim ayuktah kamakarena phale shakto nibaddhate yuktah karma phalam tyaktva shantim apnoti nashtikim ayuktah kamakarena phale shakto nibaddhate sarvo karmani manasa sanyasyaste sukham vashi navadare pure dehi naivo kurvan nakarayan sarvo karmani manasa sanyasyaste sukham vashi navadare pure dehi naivo kurvan nakarayan na kartitvam na karmani lokasso srijati prabhu na karmo phalo sanyogam svabhavastu pavartate nadatte kasachit papam na chaivo sukritim vibhu agyanena avritam gyanam teno muhyanti yantavah gyanena tu tajagyanam येषां नाशितम् आत्मनः तेषां आदित्यवज् ज्ञानं प्रकाशयति तत्परम्
तद् बुद्धयोः तदात्मानः तन्निष्ठाः तत्परायणः गच्छन्ति अपुनोरावृत्तिं ज्ञानो निर्धूतो कलमसः विद्याभिनयो सम्पन्ने ब्राह्मणे गोविहस्तिनि शुनि चैव स्वपाके च पण्डितः समदर्शिनः इहैव त्वेर्जितः सर्गो येषां साम्ये स्थितं मनः इहैव त्वेर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रहिष्यत् प्रियं प्राप्यो नो दीयत् प्राप्यो च प्रियं स्थिरो बुद्धिरसंमूढो ब्रह्मणि स्थितः बाह्योस्पर्शेषु अशक्तात्मा बिन्दत्वात्मोनि यत्सुखं स ब्रह्म योगो युक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शजा भोगा दुःखो जन एव ते आद्यन्तवन्तः कुन्तेयो न तेषु रमते वदः शक्नोति हैव यः सोढुं प्राको शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तः सुख अन्तरारामस्तथा अन्तर्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूत अधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकलमसः छिन्नद्वैधा यतात्मनः सर्वभूतहिते रतः कामो क्रोधो वियुक्तानां योतीनां यतचेतसाम् अभीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनम् स्पर्शानुकृत्वा बहिर्बह्वांश्चक्षुश्चैवान्तरे भ्रवः प्राणाप्राणौ समो कृत्वा नाशाभ्यन्तरचारिणौ यतेन्द्रियो मनोबुद्धिर् मुनीर्मोक्षोपरायणः विगतेच्छाभयो क्रोधो यः सदा मुक्तो एव स भोक्तारं यज्ञो तपसां सर्वलोको महेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं मृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्वायं योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मो संन्यासयोगो नाम पञ्चमोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु षष्ठोऽध्यायः प्रारम्भः ध्यानो योगः श्री भगवान उवाच अनाश्रितः कर्म फलं कार्यं कर्म करोति यः स संन्यासी च योगी च न निरग्निर्न चाक्रियः यं संन्यासम् इति प्राहुर्योगं त्वं विद्धि पाण्डव न हि असंन्यास्तो संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारुरस्य तस्यैव समः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मसु अनुसज्यते सर्वो संकल्पो संन्यासी योगारुढस्तदुच्यते उद्धरेत् आत्मनात्मनं नात्मनम् अवसादयेत् आत्मैव हि आत्मनो बन्धु रात्मैव रिपुरात्मनः बन्धुरात्मा आत्मनस्तस्य येनात्मैव आत्मनायितः अनात्मनस्तु शत्रुत्वे वर्तेत्वात्मैव शत्रुवत् जीतात्मनः प्रशान्तस्य
paramatma samahitaha shitoshno sukha dukhesu tatha manapamanayo gyano vijnano tattma kutastho vijitendriyah yukto iti ucchate yogi samo loshtasmo kanchanah shruhit mityari udasino madhyastho desho bandhushu sadhushu opi cha papishu samo buddhir visishvate yogi junjito satatam atmanam rahasi sthitah yogi junjito satatam atmanam rahasi sthitah ekaki yato chitvatma nirasir aparigraha suchau dese pratishthapo sthiram asanam atmanah nati uchitvam nati nicham chailajino kushatvaram tattvaikagram manah kritva yato chittendriya akriyah upo vishvasvane yunyad yogo matmo visuddhvai samam kayo shirogrivam dharayan achalam sthiraha sangprekhyo nasikagram swam disascha navalokayan prashantvatma vigato bhir brahmachari pratisthitaha manah sanjammo machitto yukto ashitamatparaha Junjannevam sadatmanam yogi niyatamanasaha shantim nirvano paramam matsangstham adigachati Junjannevam sadatmanam yogi niyatamanasaha shantim nirvano param matsangstham adigachati Nati asnatastu yoga asti na chaikantam anasnatah na chati sapna silasya jagrato naiva charjuna yuktahara viharasya yukto chestasya karmasu yukto sapnava bodhasya yoga bhavati dukshaha jadabiniyatam chityam Atmanevavatishtate nispriha sarvakamebhyo yukto iti ucchate tada jathadipo nivatastho ningati sopamasmrita jathadipo nivatastho ningati sopamasmrita yogino yato chittasyo junjato yogamatmanah Jatropo ramati chityam nirudhyam yogosevaya yatro chaivatmanatmanam pashyannatmani tushyati sukham atmantikam yatyat buddhigrahyam matindriyam vetti yatro na chaivayam sthitas chalati tattatah Yam lavadha cha param labham mannate nadhikam tataha yasmina stito no dukshena guru napi vichalate tvam vidyat dukkho sangyogo viyogam yoga sangitam sa nischayena yoktavyo yogo anirbhinna chetasa sankalpo prabhavano kamano Vaktva sarvan aseshataha mano saivendriya gramam viniyam samantataha sanai shanai ruparamed buddhya dhriti grihitvaya atmo sangstam manaha kritvana kinchido pichintayet yato yato nischarati manahas chanchalam asthiram Tatahastato niyammaitad atmanneva basamnait prashanto manasam hi enam
yoginam sukhamottamam upaiti shanto rajasam brahmabhutam makalmasam prushanto manasam hi enam yoginam sukhamottamam upaiti shanto rajasam brahmabhutam akalmasam junjannevam sadatmanam yogi vigatakalmasah sukhena brahmo sansparsham attantam sukhamashnute sarvo bhutastamatmanam sarvo bhutani chatmani ikshate yoga yuktatma sarvatro samadarshanah sarvo bhutastamatmanam sarvo bhutani chatmani ikshate yoga yuktatma sarvatro samadarshanah yo mang pashyati sarvatro sarvam cha mai pashyati tasyaham na pranashvami sa cha me na pranashvati sarva bhuta sthitam yo mam bhajati katvam asthitah sarvatha vartamana yopi sa yogi mai vartate atmopamena sarvatro samam pashyati jorjuna sukham va yodi va dukham sa yogi paramo matah si arjuna vacha jo ayam yogastvaya proktah samena madhusudana etasvaham na pashyami chanchalatvat sthitim sthiram Se Arjunvacho jo ayam yogastvaya proktah sammena madhusudana etasvaham na pashyami chanchalatvat sthitim sthiram chanchalam hi manah krishna pramati balavadvidam tasyaham nigraham manne vayorivo sudushkaram si bhagavanvacho असंशयम् महाबाहो मनो दुर्निरिग्रहम् चलम् अभ्यासेन तु कुन्तियो वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप्पो इति मे मतिः वश्वात्मना तु यतता शक्यो अवाप्तुम् उपायतः श्री अर्जुन वाच अजोतिहि श्रद्धयोपेतो योगात् चलितमानसः अप्राप्पो योगो संसिद्धिं कांगोतिं कृष्णो गच्छति से अर्जुनवाच अजोतिहि श्रद्धयोपेतो योगात् चलितमानसः अप्राप्पो योगो संसिद्धिं कांगोतिं कृष्णो गच्छति कश्चित् नो उभयो विभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतत् मे संशयं कृष्ण छेत्तुम् अर्हसि अशेषतः त्वद् अन्नः संशयस्यास्य छेत्त्वा न हि उपपद्यते से भगवान वाच पार्थो नैवेह नामत्र विनाशहस्तस्य विद्यते नहि कल्याणकृत कश्चित् दुर्गतिं तातो गच्छति प्राप्पो पुण्यो कृतं लोकान् उषित्वा शाश्वतिः समः सुचीनां श्रीमतां गेहि योगो भ्रष्टो अभिजायते अथवा योगीनाम एवो कुले भवति धीमताम एतदहि दुर्लभतरम लोके जन्मो जद्दिदृशम तत्रोतम बुद्धि संयोगम लभति पौर्वोदेहिकम जतति च ततो भूयः
संसिद्धौ कुरुनन्दनो पूर्वाभ्यासेन तेनैव ह्रियते हि अवसो अपि स जिज्ञासुरोपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नात् यतो मानस्तु योगी संशुद्ध किल्विषः अनेको जन्म संसिद्ध स्ततो याति परं गतिं तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्योश्चाधिको योगी तस्मात् योगी भवार्जुन तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्योश्चाधिको योगी तस्मात् योगी भवार्जुन योगीनाम् अपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजति यो मां स मे युक्तो तमो मतः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्वायं योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमो योगो नाम षष्ठोऽध्यायः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु सप्तमोऽध्यायः प्रारम्भः ज्ञानविज्ञानयोगः श्रीभगवान् उवाच मय्याशक्तमनः पार्थो योगं युञ्जन्मदाश्रयोः असंशयं समग्रं मां यथा ज्ञास्योऽसि तच्छृणु ज्ञानं ते अहं सविज्ञानम् इदं वक्ष्यामि अशेषतः जज्ज्ञात्वा नेह भूयो अन्नज् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिज्जतति सिद्धये जततामोऽपि सिद्ध्यानां कश्चित् मां वेत्ति तत्ततः भूमिराप अनलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरियाम् इतस्तु अन्यां प्रकृतिं विद्धि मे परां जीवो भूतं महाबाहो जयेदं धर्जते जगत् एतज्जोनीनि भूतानि सर्वाणि इति उपधारयो अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं न्यान्यात् किञ्चित् अस्ति धनञ्जयो मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसो अहम् अप्सुकन्तेयो प्रभास्मि शशिसूर्जयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं निषु पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसु जीवनं सर्वभूतेषु तपोश्चास्मि तपःशिषु बीजं मां सर्वभूतानां विद्धि पार्थो सनातनं बुद्धिर्बुद्धिमतामस्मि तेजो तेजसि नामहं बलं बलवतां चाहं कामो रागो विवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ जे चैव सत्तिकाभावा राजोसहस्तमसाश्च जे मत्तो एवेति तानो विद्धि न तु अहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् महितं नाभिजानाति मामेभ्यो परमव्ययं त्रिभिर्गुणमयैर्भावैरेभिः
sarvamidam jagat mahitam nabhi janati mamebhyo paramabhayam daivihi esha gunamai mama maya durattaya mamebo je prapadante mayametam tarantite namam duskritino mudaha prapadante naradhamaha mayaya parito jnana asuram bhavamasritaha chaturvida bhayante mam janaha sukritino arjuna arto jigyasur artharthi gyani cha bhartarshava tesham gyani nikto yukto eko bhaktir visishvate priyo hi gyanino iti artham aham sa cha mama priyah udaraha sarvo evaite gyani tvatmaivo me matam asthitaha swahi yuktatma mamevanuttamam gatim bahunam janmanamante gyanobano mam prapaddati vasudevah sarvamiti samahatta sudurlabah kamaistvaistvair hito jnanah prapaddante annadevatah tvam tvam niyamam asthayo prakitva niyotah svaya yo yo yam yam tanum bhaktah shraddhayarchitamichyati tasyo tasyachalam sradhyam tameva vidadhami aham shataya shraddhaya yuktah tasyaradhanam mihate labhate cha tatah kaman mayaivo bhitana hitano antobhattu phalam tesham tadbhavati alpamedasam devano devo jajo janti madbhakta janti mamapi abhyaktam vyaktim apanyam mannante mam abuddhayoh param bhavam ajananto mamabhayam anuttamam naham prakashah sarvasyo jogo maya samabhritah mudoyam nabhi janati loko mam ajam abhayam vedaham samiti tani vartamanani charjuno bhavishyani cha bhutani mam tu vedo na kaschano icchadesha samutthena dando mohena bharato sarva bhutani sammoham sarge yanti parantapo yesham tu antagatam papam jananam punno karmanam te dando mohonirmukta bhajante mam diravrataha jara marano mokshayo mamasritto jatanti ye te brahmo tad viduhu krishnam adhyatmam karmo chakhilam shadhi bhutadhi dvaivam mam shadhi yagyam cha je viduhu prayano kalyopi cha mam te vidur yukto chetasah shadhi bhutadhi dvaivam mam shadhi yagyam cha je viduhu prayano kalyopi cha mam te vidur yukto chetasah om tat sat iti simad bhagavad gita su upanishad su brahma vidyayam yoga shastre sri krishna arjuna sangvade gyano vigyano yoga namo saptamo adhyayah samaptah atho simad bhagavad gita su upanishad su ashtamo adhyayah prarambah akshara brahma yogah si arjuna vacha kim tat brahma kim adhyatvam kim karma purushottama
अधिभूतम च किं प्रोक्तम अधिदैवम किमुच्यते श्री अर्जुनवाच किं तत् ब्रह्म किं आध्यात्वम किं कर्म पुरुषोत्तम अधिभूतम च किं प्रोक्तम अधिदैवम किमुच्यते अधियज्ञः कथम को अत्रो देहे अस्मिन् मधुसूदन प्रयाण काले च कथम गेयो वशी नियतात्मभि से भगवान वाच अक्षरम ब्रह्म परमं स्वभावो आध्यात्म उच्यते भूतो भावद भवो करो विसर्गः कर्म संगितः अधिभूतं खरो भावः पुरुषश्चाधि दैवतम् अधियोग्यो अहमेवात्र देहे देहो भृतांबर अन्तःकाले च मामेव स्मरण उक्त्वा कलेवरम् यः प्रयाति स मदभावम् याति नास्ति अत्र संशयः जं जं वाऽपि स्मरन् भावं त्यजति अन्ते कलेवरं त्वं तमेवैति कन्तेयो सदास्तद्भावभावितः तस्मात् सर्वेषु कालेषु मां मनुस्मर युद्ध च मयि अर्पितो मनोबुद्धिर् मामयि पश्यसि असंशयं तस्मात् सर्वेषु कालेषु माम अनुस्मर युद्ध च मय्यार्पित मनो बुद्धिर् मामे वैश्यसि असंशयम् अभ्यासो योगयुक्तेन चेतसा नानुगामिना परम पुरुषं दिव्यं जाति पार्थानु चिन्तयन् अभ्यासो योगयुक्तेन चेतसा नानुगामिना परम पुरुषं दिव्यं याति पार्थानुचिन्तयन् कोविं पुराणं अनुशासितारं मनोरणीयं समनुस्मरेज्यः सर्वस्य धातारं अचिन्तरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणम् अवेश्य सम्यक् सत्वं परं पुरुषम् उपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद् जतयो वितरागः यदिच्छन्त ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनो हृदि निरोद्ध च मूर्धि आधायात्मनः प्राणम् अस्थितो योगधारणम् ओमीति एकाक्षरं ब्रह्मो व्याहरन् ममनुस्मरन् य प्रयाति त्यजन् देहं स याति परमां गतिं सर्वोदाराणि संयम्य मनो हृदि निरुद्ध च मूर्धि आधायात्मनः प्राणम् आस्थितो योगधारणम् ओमीति एकाक्षरं ब्रह्म बहरन् मम अनुस्मरन् यः प्रयाति त्यजन देहं स याति परमां गतिम् अनन्न चेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थो नित्यो युक्तस्य योगिनः माम् उपेत्तो पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मनः संसिद्धिं परमां गतः अब्रह्म भुवनालोकः पुनरावर्तिनः अर्जुन ममोपेत्तो तु कन्तेयो पुनर्जन्म न विद्वति सहस्रयुगपर्यन्तं महर्षत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं ते अहोरात्रो विदो जनः अव्यक्तात् व्यक्तयोः सर्वः प्रभवन्ति अहोरागमे
रात्रागमे प्रलीयन्ते तत्रैवाव्याक्तो संगके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे अवशः पार्थो प्रभवति अहरागमे परः तस्मात्तु भावो अन्यो अव्याक्तो अव्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्वति अव्यक्तो अक्षरो इति उक्तः स्तम आहु परमां गतिं यं प्राप्तो न निवर्तन्ते तद्ध्यामो परमं मम अव्यक्तो अक्षरो इति उक्तः स्तम आहु परमां गतिं यं प्राप्तो न निवर्तन्ते तद्ध्यामो परमं मम पुरुषः स परः पार्थो भक्त्या लभन्ति त्वनन्नया यास्यन्तः स्थानि भूतानि जेनो सर्वमिदं ततं यत्रो काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यन्ति त्वं कालं वक्ष्यामि भरतर्षभ यत्रो काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति त्वं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्रो प्रयाता गच्छन्ति ब्रह्मो ब्रह्मो विदोजनः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायणं तत्रो चांद्रमसं योतिर् योगी प्राप्य निवर्तते धूमो रात्रिः तथा कृष्णः षण्मासा दक्षिणायनं तत्रो चांद्रमसं योतिर् योगी प्राप्य निवर्तते शुक्लो कृष्णे गति हि एते जगतः शाश्वते मते एकया याति अनावृत्तिम् अन्यया वर्तते पुनः शुक्लो कृष्णे गति हि एते जगतः शाश्वते मते एकया याति अनावृत्तिम् अन्यया वर्तते पुनः नैते श्रीति पार्थो जानन् योगी मह्यति कश्चनो तस्मात् सर्वेषु कालेषु योगो युक्तो भवार्जुनो वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्योफलं प्रदिष्टम् अक्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्दं वेदेषु यज्ञेषु तपःषु चैव दानेषु यत् पुण्योफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्दं ॐ तत्सत् इति श्रीमद्भगवत् गीतासु उपनिषत्सु ब्रह्मविद्यायां योगो शास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरो ब्रह्मयोगो नाम अष्टमोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु नवमोऽध्यायः प्रारम्भः रायो विद्या रायो गुह्य योगः श्री भगवान् वाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयभि ज्ञानं विज्ञानसहितं यद्ज्ञात्वा मोक्षस्य शुभाद् राजविद्वा रायगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्मं सुसुखं कर्तुमव्ययम्
अश्रद्धानः पुरुषा धर्मस्यास्सो परन्तप अप्राप्मां निवर्तन्ते मित्तु संसार बत्मनि मया ततमिदं सर्वं जगत अव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्स्थानि भूतानि पश्यमे योगमैश्वरं भूतो भृत् न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहानो तथा सर्वाणि भूतानि मत्स्थानि इति उपधारयो सर्वभूतानि कन्तेयो प्रकृतिं यान्ति मामिकं कल्पक्षये पुनस्तानि कल्पाद्दौ विसृज्यामि अहं प्रकृतिं स्वाम् अवष्टभ्यो विसृज्यामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसं प्रकृतेर्वशात् न च मां तानि कर्माणि निवर्णन्ति धनञ्जयो उदासीनवदासीनम् असक्त्यं तेषु कर्मसु मयाधक्षेण प्रकृतिः स्वीयते सचराचरं हेतूनानेन कन्तेयो जगद्विपरिवर्तते अवजानन्ति मां मूढा मनुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघाशामोघकर्मानो मोघोज्ञानविचेतसः राक्षसीम् असुरीञ्चैव प्रकृतिं महिनीं श्रुतः महात्मनास्तु मां पार्थो दैवीं प्रकृतिमाश्रितः भजन्ति अनन्य मनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तु मां यतन्तश्च धीरव्रतः नमस्वन्तश्च मां भक्त्या नित्ययुक्ता युपासते ज्ञानो यज्ञेन चापि अन्ने जजन्तु मां उपासते एकत्वेन पृथकत्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वाधा अहम् अहमौषधं मन्त्रो अहम् अहं मे वाज्यम् अहम् अग्निम् अहम् हुतं पिताहमस्यो जगतमाता धाता पितामह वेद्यं पवित्रमङ्कारो रिको सामो जजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं तपामि अहम् अहं वर्षं निगृह्णामि उत्सृज्यामि च अमृतं चैव मृत्युश्च सतसच्चाहम् अर्जुन त्रैविद्वा मां सोमोपहापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमास्वाद्यो सुरेन्द्रलोकं वस्नन्ति दिव्यानो दिवि देवभोगानो ते त्वं भूत्वा स्वर्गो लोकं विशालं क्षिणे पुण्ये मत्तलोकं विशन्ति एवं त्रयीधर्मम् अनुप्रपन्या गतागतं कामो कामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जनः पर्युपासति तेषां नित्ताभियुक्तानां योगक्षेमं वहाम्यहं ज्येयोऽपि अन्नदेवता भक्त्या जजन्ते श्रद्धयान्वितः तेयोऽपि मामेव कुन्तेयो जजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भक्त्या च प्रभुरेव च न तु माम् अभिजानन्ति तत्तेनातश्चवन्ति ते यान्ति देवव्रता देवानो पितृण यान्ति पितृव्रतः भूतानि यान्ति भूतेज्या
यान्ति मद्याजिनो ओपीमाम पत्रं पुष्पं फलं तोयम् जो मे भक्त्या प्रजच्छति तदहं भक्ति उपहृतम् अश्नामि प्रजतात्मनः यत् करोषि यद् अश्नासि यद् युहोषि ददासि यत् यत् तपस्सि कुन्तेयो तत् कुरुष्व मदर्पणम् शुभाशुभो फलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् उपैश्वसि समो अहम् सर्वभूतेषु न मे देशोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चापि अहम् अपि चेत् सुदुराचारो भजति माम् अनन्यभाग् सदुरेव समन्तव्यः सम्यक् व्यवोषित हि स्वः क्षिप्रं भवति धर्मात्मा सच्छान्तिं निगच्छति कौन्तेयो प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थो व्यपाश्रितो येयोऽपीषु पापो जोनयोः स्त्रियो वैश्यस्तथा शूद्रः स्तेयोऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्या भक्त्या राजर्षयोस्तथा अनित्यम् असुखं लोकम् इमां प्राप्यो भजस्व मां मन्मना भवो मद्भक्तो मद्याजी मां नमस्कुरु ममे वैश्यसि युक्तैवम् आत्मनं मत्परायणः ओम तत्सत् इति भगवद् गीतासु उपनिषत्सु ब्रह्म विद्वायं योगो शास्त्री श्री कृष्ण अर्जुन संवादे राजो विद्यारायो गुह्य योगो नाम नवमोऽध्यायः समाप्तः अथो श्रीमद् भगवद् गीतासु उपनिषत्सु दशमोऽध्यायः प्रारम्भः श्री विभूतियोगः श्री भगवान् वाच भूयो एव महाबाहो शृणु मे परमं वचः यत्ते अहं प्रियमानायो वक्ष्यामि हितकामया न मे विदुः सुरगणः प्रभवं न महर्षयोः अहम् आदिर्हि देवानां महर्षीनाञ्च सर्वशः जो माम् अजम् अनादिञ्च वेत्ति लोकमहेश्वरम् असङ्मूढः समर्थेषु सर्वपापैः प्रमुच्यते जो माम् अजम् अनादिञ्च वेत्ति लोकमहेश्वरम् असङ्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असङ्मोहो क्षमा सत्यं दमः समः सुखं दुःखं भवो अभावो भयं च अभयमेव च अहिंसा समता तुष्टिः तपो दानं जसो अजसः भवन्ति भावा भूतानां मत्तो एव पृथक् वेदः महर्षयोः सप्तो पूर्वे चत्वारो मनवहस्तथा मद्भावा मानसा याता येषां लोक इमः प्रियः एतां विभूतिं योगञ्च ममो यो वेत्ति तत्ततः स अविकम्पेन योगेन युज्यते नात्र संशयोः अहं सर्वस्व प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधाभाव समन्वितः मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं त्वं येन माम् उपयान्ति ते
तेषां एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मो भावस्थो ज्ञानदीपेन भाष्यता। श्री अर्जुन वाच परम ब्रह्म परमं धामो पवित्रं परमं भवानो पुरुषं शाश्वतं दिव्यं आदिदेवं अजं विभुम् आहुस्तं ऋषयोः सर्वे देवर्षीर नारदस्तथा अशीतो देवलो व्यासः स्वयं चैव बभृषि मे सर्वं एतत् ऋतं मन्ये जन्मं वदसि केशव न हि ते भगवन् व्याक्तिं विदुर्देवा न दानवः सर्वं एतत् ऋतं मन्ये जन्मं वदसि केशव न हि ते भगवन् व्याक्तिं विदुर्देवा न दानवः स्वयं मेवात्मनात्मनं वेत्थो त्वं पुरुषोत्तमो भूतो भावन भूतेश देवदेवो जगत्पते वक्तुम् अर्हसि अशेषेण दिव्या हि आत्मो विभूतयोः जाभिर् विभूतिभिर् लोकान् इमांस्तं व्यपोत्तिष्ठसि कथं विद्याम् अहं योगिं स्तं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तो ओषि भगवन् मया विस्तरेणात्मनो योगं विभूतिञ्च जनार्दनो भूयोः कथयो तृप्तिर्हि शृण्वतु नास्ति मे अमृतम्। श्री भगवान् वाच हन्तो ते कथयिष्यामि दिव्या हि आत्मो विभूतयोः प्रधान्यतः कुरुश्रेष्ठो नास्ति अन्तो विस्तारस्य मे अहमात्मा गुराकेशो सर्वो भूताशयस्थितः अहमात्मा गुराकेशो सर्वो भूताशयस्थितः अहम् आदिश्च मध्यञ्च भूतानाम् अन्त एव च आदित्यानाम् अहम् विष्णुर्ज्योतिषाम् रविरंशमानो मरीचिर्मरुतामस्मि नक्षत्राणाम् अहम् शशि वेदानाम् सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसं वशूनां पावकश्चास्मि मेरुः शिखोरीणामहं पुरोधः शाञ्च मोक्षं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगुरहं गीरामस्मि मेक अक्षरं यज्ञानं जपो यज्ञोऽस्मि स्थावराणां हिमालयः अशक्तः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्ध्यानां कपिलो मुनिः उच्चैश्रवसमस्यानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधुक् प्रयोजनाश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो जादसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं
mriganancho mrigando aham vaine teyascho pakshinam pavanaha pravatamasmi ramaha sastro vritamaham jhasanam makaraschasmi sotosam upi yannavi sarganam adirantascho madhanchaivaham arjuno adhato vidva vidyanam badaha pravadatamaham aksharanam akarosmi dandaha samasikasacha ahamivakshayam kalo dhata aham vishyato mukha mrittuhu sarvo harascham mudbhavascha bhavishyatam mrittuhu sarva harascham mudbhavascha bhavishyatam kirtihi srid baku cha narinam sritir medha dhritihi kshama brihatsamo tatha shamnam gayatri chandasamaham masanam margosisso aham ritunam kusumakaraha dutam chalayatamasmi teyahas teyosvi namaham jayovasmi vyavasayosmi satyam satyabhatamaham vrishinam vasudeva asmi pandavanam dhananjayoho muninam opi aham vyasaha kavinam ushanakavihi dando damayatamasmi nitirasmi jigishatam maunam chaivasmi guhyanam jnanam jnano vatamaham jachapi sarvabhutanam bijam tad aham arjuna na tadasti vinayat shat maya bhutam characharam nanto asti mamo divyanam vibhuti nam parantapa esho tat uddeshatah prakto vibhuter vistaro maya yajyat vibhuti mat satyam srimat uryutam eva va tattad eva avagaccho tvam mamoteyo amsa sambhavam yajyat vibhuti mat satyam srimat uryutam eva va tattad devavagaccho tvam mamoteyo amsa sambhavam athava bahunaitena kingatena tavarjuna vistabhyaham idam krishnam ekansena sthito jagat om tat sat iti simad bhagavad gitasu upanishatsu brahmo vidvayam yoga shastre sri krishna arjuna sangvade vibhuti yoga namo dasamodhyayo samaptah अथो श्रीमद् भगवद् गीतासु उपनिषत्सु एकादशोऽध्यायः प्रारम्भः विश्वरूपदर्शनयोगः श्री अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्मसंगीतं यत्तयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्पायौ हि भूतानां श्रुतौ विस्तरसो मया तत्तः कमलपत्राक्षो महात्यम् ओपी च वयम् एवम् एतज्जतथ तम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपं वैश्वरं पुरुषोत्तम मन्नसे यदि तच्छक्यं मया द्रष्टुम् इति प्रभु योगेश्वरो ततो मे त्वं दर्शयात्मनम् अभयम् श्री भगवान् उवाच पश्योमि पार्थरूपाणि शतोषु अथो सहस्रशः
नाना विधानि दिव्यानि नाना वर्णाकृतीनि च पश्यादित्तानो वसूनो रुद्रानोऽसीनौ मरुतस्तथा बहूनि अदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत् कृष्णं पश्याद्दो सचराचरं ममो देहे गुराकेश जच्चान्न द्रष्टुमिच्छसि न तु मम शक्षसि द्रष्टुम् अनेनैव सचक्षुषा दिव्यं ददामि ते चक्षुः पश्यामि योगमैश्वरम् संजय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थायो परमं रूपमैश्वरम् अनेकवक्तोनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्धतायुधम् दिव्यो माल्यांबरोद्धरम् दिव्यो गंधानुलेपनम् सर्वाश्चर्यमयम् देवम् अनंतं विश्वतो मुखम् दिवि सूर्य सहस्रस्य भवेद् युगपत् उत्थिता यदि वा सदृशी सा साद्भासहस्तस्य महात्मनः तत्रैकस्तो जगत्कृष्णं प्रविभक्तो मनेकोधा अपश्यद्देवदेवस्य शरीरे पाण्डवहस्तदा ततो स विस्मयाविष्टो हृष्टो रोमा धनञ्जयः प्रणम्यो शिरसा देवं कृताञ्जलिरभाषतो श्री अर्जुन वाच पश्यामि देवास्तव देव देहे सर्वांस्तथा भूत विशेष संघान ब्रह्मानमीशं कमलासनस्तं ऋषिंश्च सर्वानुरागांश्च दिव्यान् अनेकबाहूरुदरवक्तनेत्रं पश्यामि तं सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विशेषरवीशरूप किरीटिनं गदिनं चक्रिणं च तेजोरसिं सर्वतो दीप्तमन्तं पश्यामि त्वं दुर्निरीक्षं समन्ताद् दीप्तानलार्कोद्युतिमप्रमेयं तमाक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निदानं तमाब्बयो शाश्वतो धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमाद्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वं दीप्तो हुताशवक्तं सतेजसा विश्वमिदं तपन्तं दाव्या पृथिव्योरिदमन्तरं हि व्याप्तं तजैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपमुग्रं तवेदम् लोकोत्रयं प्रोवथितं महात्मन् ओमीहि त्वां सुरसंघा विशन्ति केचिद्भीता प्राञ्जलयोः गृह्णन्ति अस्तीति उक्त्वा महर्षिसिद्धसंघः
स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलादिभिः रुद्रादित्ता बसवो ये च साध्या विशेयसिनौ मरुतश्चोष्मपाश्च गन्धर्वजक्षासुरसिद्धसङ्गा वीक्षन्ते त्वं विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्तृणेत्वं महाबाहो बहुबाहुरूपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रवोथितास्तथाहं नवः स्पृशं दीप्तमनेकवर्णं व्यत्याननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रवथितान्तरात्मा धृतिं न विन्दामि समञ्च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव काला नलसन्निभानि दिशो न जाने न लभे च शर्मो प्रसीद देवेश जगन्निवास ओमी च त्वं धृतराष्ट्रपुत्रः सर्वे सहैवावनिपालसङ्घै भीष्मो द्रोणः सुतपुत्रोस्तथासौ सहास्मदीयै रपिजोधमुक्षै वक्त्राणिते तरमनाविशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गै यथा नदीनां बहवोऽम्बुवेगः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राणि अभिविज्ज्वलन्ति यथा प्रदीप्तं जलनं प्रतङ्गा विशन्ति नासायु समृद्धवेगः तथैव नासायो विशन्ति लोकः स्तवापि वक्त्राणि समृद्धवेगः लेलीह्यसे ग्रसमानः समन्ताद् लोकान् समग्रान् वदनैर्जलदभि तेयोभिरापूर्य जगत्समग्रं भासन्तवोग्रहा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरो प्रसीदो विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्री भगवान् वाचो कालोऽस्मि लोको क्षयकृत् प्रविद्धो लोकान् समार्हतुमिह प्रवृत्तः ऋतेऽपि त्वं न भविष्यन्ति सर्वे जे अवस्थितः प्रत्यनिकेषु जोधः श्री भगवान् वाचो कालोऽस्मि लोको क्षयकृत् प्रवृद्धो लोकान् समार्हतु मिह प्रवृत्तः ऋतेऽपि त्वं न भविष्यन्ति सर्वे जे अवस्थितः प्रत्यनिकेषु जोधः त्वस्मात्त्वम् उत्तिष्ठो जसो लभस्यो जित्वा शत्रूणभुङ्क्षो राज्यं समृद्धं
मयै वैते निहतः पूर्वमेव निमित्तमात्रं भव सोऽवसाचीन्। द्रोणं च भीष्मं च जयोद्रथं च कर्णं तथान्यान् अपि योधवीरान् मया हतांस्त्वं जहिमां वथिष्ठा युद्धोऽस्य जेता शिरने शपत्नान्। संजय वाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूयो एवाहो कृष्णं सगदगदं भीतभीतः प्रणम्य। श्री अर्जुन वाच स्थाने ऋषिकेशो तवो प्रकृता जगत् प्रहस्यत्तनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्वन्ति च सिद्ध संगा कस्माच्चते न नमेरन् महात्मन् गरीयसे ब्रह्मणो ओपियादिकर्ते अनन्तदेवेशो जगन्निवासो त्वमाक्षरं सदसत् तत्परं यत् तमादिदेवः पुरुषो पुराणः तमस्य विश्वस्य परं निदानं वेत्त्वा शिवेद्यं च परं च धाम तया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणो शशाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताद् अथ पृष्ठतस्ते नमस्तु ते सर्वतो एव सर्वो अनन्तवीर्यामितो विक्रमस्त्वं सर्वं समाप्नोऽसि ततोऽसि सर्वः। सखेतिमत्या प्रसवं यदुक्तं हे कृष्ण हे जादव हे सखेति अजानता महिमानं तवेदं मया प्रमादाद् प्रणयेन वापि जच्चावहासार्थम् असत्कृतयोऽसि विहारसज्जासनभोजनेषु एको अथो वाऽपि अच्युतो तत्समक्षं तत्क्षामये त्वम् अहम् अप्रमेयम्। पीतासि लोकोऽस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्ति अभ्याधिकः कुतो अन्यो लोकोऽस्त्रयेयोऽपि अप्रतिमो प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहमेशमीडं पीतेव पुत्रस्य सखेव सख्यो प्रियः प्रियायार्हसि देवो सोढुम्। अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शयो देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्त मिच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवभीष्ममूर्ते। श्री भगवान् वाच
श्री भगवान वाचो मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितं आत्मयोगात् तेजोमयं विश्वमनंतमाद्यं यन्मे तद् अन्येन न दृष्टपूर्वं न वेदो यज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यो अहं नृलोके द्रष्टुं तद् अन्येन कुरु प्रवीर माते व्यथामा च विमूढभावो दृष्ट्वा रूपं घोरम इद्रेग ममेदं व्याप्येत भि प्रीतो मनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय वाच इत्वार्जुनं वसुदेवः स्ततोक्ता स्वकं रूपं दर्शयमासो भूयः आशासयामासो च भीतमेनं भूत्वा पुनः सौम्यो वपुर्महात्मा श्री अर्जुन वाच दृष्टेदं मनुषं रूपं तव सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेतः प्रकृतिं गतः श्री भगवान् उवाच सुदुर्दर्शनमिदं रूपं दृष्टवानोऽसि जन्म देवायोऽपि अस्वरूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन च चेज्जया शक्यो एवं विधो द्रष्टुं दृष्टवानोऽसि मां यथा भक्ता तु अनन्या शक्यो अहम् एवं विधो अर्जुन ज्ञातुं द्रष्टुं च तत्तेन प्रवेष्टुञ्च परन्तपो मत्कर्म कृत् मत्परमो मद्भक्तो संगवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनो योगो नामो एकादशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु द्वादशोऽध्यायः प्रारम्भः भक्तियोगो श्रीअर्जुनवाच एवं सततो युक्ता ये भक्त्यास्त्वं पर्युपासते ये चापि अक्षरमव्याप्तं तेषां के योगवित्तमः शिवभगवानवाच मय्याविश्वो मनो ये मां नित्ययुक्ता युपासते श्रद्धया परयोपेतहस्ते मे युक्तो तमामतः जे तु अक्षरं मनिर्देश्यम् अव्याक्तं पर्युपासते सर्वत्र गमचिन्तं च कुटस्थम् अचलं ध्रुवं संनियमेन्द्रियग्रामं सर्वत्र समबोद्धयोः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशो अधिकोत्तरहस्तेषाम् अव्याक्त्यासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहो बद्भिरवाप्यते जेतु सर्वाणि कर्माणि मयि संन्यस्यो मत्परः अनन्येनैव योगेन मां धयन्तो युपासते ते
तेषामहं समुद्धर्त्वा मृत्यु संसार सागरात् भवामि नाचिरात् पार्थो मय्यावेशित चेतसाम् मयि एव मनो आद्धत्स मयि बुद्धिं निवेशयो निवशिष्यसि मय्येव अतो ऊर्ध्वं न संशयोः अथो चित्त्यं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासो योगेन ततो मामिच्छाप्तुं धनंजयो अभ्यासे अपि असमर्थयसि मत्कर्म परमो भवो मदर्थम ओपि कर्माणि कुर्वं सिद्धिम अवाप्सि अथैतद् ओपि अशक्तयोसि अथैतद् ओपि अशक्तयोसि कर्तुं मद्योगमाश्रितः सर्वो कर्म फलत्यागम् ततो कुरु जतात्मवान् श्रेयो हि ज्ञानम् अभ्यासाज् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागः त्यागाच्छान्तिरनन्तरम् अद्देष्टा सर्वभूतानां मैत्रियः करुण एव च निर्ममो निरहङ्कारः समो दुःखो सुखः क्षमी सन्तुष्टः सततं योगी जतात्मा दृढनिश्चयः मज्जात्पीतमनोबुद्धिर्जो मद्भक्तो स मे प्रियः यस्मात् न उद्दीयते लोको लोकात् न उद्दीयते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षकः शुचिर्दक्षो उदासीनगतव्यतः सर्वारम्भपरित्यागी जो मद्भक्तो स मे प्रियः जो न हृष्यति न दृष्टि न शचति न कङ्खति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयो शीतोष्णो सुखो दुःखेषु समः सङ्गविवर्जितः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णो सुखो दुःखेषु समः सङ्गविवर्जितः तुल्यो निन्दः स्तुतिर्मौनी सन्तुष्टजेन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः जेतु धर्मामृतमिदं यथोक्तं पर्युपासति जेतु धर्मामृतमिदं यथोक्तं पर्युपासति शब्दधानामत्परमा भक्तहस्ते अतीव मे प्रियः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगो शास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु त्रयोदशोऽध्यायः प्रारम्भः क्षेत्रो क्षेत्रज्ञो विभागयोगः श्रीभगवानुवाच इदं शरीरं कन्तेयो क्षेत्रम् इति अविदीयते एतद्य वेत्ति त्वं प्राहु क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रो क्षेत्रज्ञयोर्ज्ञानम् जत्तज् ज्ञानं मतं मम तत्क्षेत्रं जच्च जद्रिक् च जद्विकारी जतश्च जत् स च जो जत्प्रभावश्चो तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधै पृथक् ब्रह्मसूत्रो पदैश्चैव हेतुमद्भिर्विनिश्चितै
महाभूतानि अहंकारो बुद्धिरव्याक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चोच्चेन्द्रियो गोचरः इच्छाद्देशः सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन स्वविकारम् उदाहृतम् अमानित्यम् अदम्भित्वम् अहिंसा क्षान्तिराजवम् आचार्योपासनं शौचम् स्तज्यमात्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहंकार एव च जन्म मृत्यु जरा व्याधि दुःखो दोषानुदर्शनम् अशक्तिरनभिषङ्गः पुत्रोदारो गृहादिषु नित्यञ्च समोचित्तत्वम् इष्टानिष्टोपोपत्तिषु मयि चानन्नयोगेन भक्तिरव्याभिचारिणी विविक्तो देशो सेवित्यम् अरतिर्जनो संसदि आध्यात्मज्ञाननित्वत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानम् जदतो अन्यथा गेयं यत्तत् प्रवक्ष्यामि यद्ज्ञात्वामृतमश्नुते अनादिमत् परं ब्रह्म नाशत् उच्यते सर्वतः पाणिपादं तत्सर्वतो क्षीरमुखं सर्वतः श्रुतिमल्लोके सर्वम् आवृत्तिष्ठति सर्वेन्द्रियो गुणाभासं सर्वेन्द्रियो विवर्जितम् अशक्तं सर्वभृच्चैव निर्गुणं गुणोभोक्त्री च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् अविज्ञेयं दूरस्त्वं चान्तिके च तत् अविभक्तञ्च भूतेषु विभक्तमिव च स्थितं भूतो भर्ति च तज्ज्ञेयं ग्रोसिष्णु प्रभविष्णु च अविभक्तञ्च भूतेषु विभक्तमिव च स्थितं भूतो भर्ति च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषाम् ओपि तज्जतिः तमसः परमुच्यते ज्ञानं गेयं ज्ञानगम्यं हृदि सर्वस्वोऽभिष्ठितम् इति क्षेत्रं तथा ज्ञानं गेयं चोक्तं समासतः मद्भक्तो एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादि उभौरपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् कार्योकर्णकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भक्तित्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजानुगुणान् कारणं गुणसङ्ग अस्य सदसद्योनि जन्मसु पुरुषः प्रकृतिस्थ हि भुङ्क्ते प्रकृतिजानुगुणान् कारणं गुणसङ्ग अस्य सदसद्योनि जन्मसु उपोद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चापि उक्तो देहेयोऽस्मिन् पुरुषः परः ज एवं वेत्ति पुरुषं प्रकृतिं च गुणैशो य एवं वेत्ति पुरुषं प्रकृतिं च गुणैशो
sarvatha vartamano pi na sa bhuyo avijayate dhanenatma nipashvanti kechid atmanam atmana anne sankhena yogena karma yogena chapare anne tu evam ajanantah srutyanebhyo upasati anne tu evam ajanantah srutyanebhyo upasati teyopi chati taranti eva mrityum shruti parayanah anne tu evam ajanantah srutyanebhyo upasati teyopi chati taranti eva mrityum shruti parayanah yavat sanjayate kinchit satyam sthavar jangamam khetro khetrogyo sanyogat tad viddhi bharatarshava yavat sanjayate kinchit satyam sthavar jangamam khetro khetrogyo sanyogat tad viddhi bharatarshava samam pashyan hi sarvatro samavasthitam ishvaram na hinaha stvatman atmanam tato yati paramgatim prakitvaibo cha karmani kriyomanani sarvasah yah pashvati tathatmanam akartvaram sa pashvati yada bhuto prithak bhava mekastam anupashvati tato eva cha vistvaram brahma sampaddati tada yada bhuto prithak bhavam ekastam anupashvati tato eva cha vistvaram brahma sampaddati tada anadityat nirgunatyat paramatmayam abhayaho sarirastayo pikanteyo na karoti na lippati yatha sarvagatam sokshmat akasam nopolippate sarvatra avasthito dehe tathatma nopolippate yatha prakasayate kaha krishnam lokamimam ravihi khetram khetri tatha krishnam prakasayati bharata yatha prakasayati ekaha krishnam lokamimam ravihi khetram khetri tatha krishnam prakasayati bharata khetro khetrogyo revam antaram jnana chakshusha khetro khetrogyo revam antaram jnana chakshusha bhuto prakritim mokshancha je vidur janti te param om tat sat iti simad bhagavad gitasu upanishatsu brahmo vidyayam yoga shastre shri krishna arjuna sangvade khetro khetrogyo vibhag yoga namo trayodasho dhyayah samaptah atho simad bhagavad gitasu upanishatsu चतुर्दशो अध्यायः प्रारम्भः गुणत्रयो विभाग योगः श्री भगवान वाच परम भूयः प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमं यज्ञत्वा मुनयः सर्वे परम सिद्धिम् इतो गतः इदं ज्ञानम् उपाश्रित्य ममो साधर्मम् आगतः सर्गे योपि नोपजायन्ते प्रलयेन व्यथन्ति च ममो जनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं संभवः सर्वभूतानां ततो भवति भारत सर्वो जनिषु कन्तेयो मूर्तयोः संभवन्ति यः सर्वो जनिषु कन्तेयो मूर्तयोः संभवन्ति यः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता
satyam rajahastama iti gunaha prakriti sambhavaha nibadnanti mahabaho dehe dehinam abhayam tatro satyam nirmalatya prakashakam anamayam sukho sangheno vadnati gyano sangheno chanagha rajo ragatmakam vidhi trishna sango samudbhavam tan nibadnati kanteyo karma sangheno dehinam tamahastu ajnanajam vidhi mohanam sarvadehinam pramadalasyo nidravi tan nibadnati bharata satyam sukhe sanjayati rajah karmoni bharata jnanam abritto tu tamah pramade sanjayati uto rajah tamahaschabhi bhuya satyam bhavati bharata rajah satyam tamaschaivo tamah satyam rajahastatha sarvodvareshu deheyasmin prakaso upajayati jnanam jadatada vidyat vibridham satyam iti uto sarvodareshu deheyasmin prakaso upajayati jnanam jadatada vidyat vibridham satyam iti uto लोभः प्रवृत्तिरारम्भः कर्मणाम् अशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षव अप्रकाशो अप्रवृत्तिश्च प्रमादो मोहो एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दनो जदा सत्ये प्रवृद्धेतु प्रलयं जाति देहवृत् तदोत्तमो विद्वान् लोकानो अमलानो प्रतिप्रद्यते रजसी प्रलयं गत्वा कर्मसंगीषु जायते तथा प्रलीनः तमसी मुरोजनीषु जायते कर्मणः सुकृतो स्वाहु सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं अज्ञानं तमसः फलं सत्यात् संजायते ज्ञानं रजसो लोभ एव च प्रमादो मोहौ तमसो भवतो अज्ञानं एव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जघन्य गुणो वृत्तिस्था अधो गच्छन्ति तामसः नान्यं गुणेभ्यो कर्तारं जदा दृष्ट्वानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं स अधिगच्छति गुणानो एतानो अतित्तत्रिनो देही देहो समुद्भवानो जन्म मृत्यु जरा दुःखैर विमुक्तो अमृतमश्नुते गुणान एतान अतित्तत्रिनो देही देहो समुद्भवानो जन्म मृत्यु जरा दुःखैर विमुक्तो अमृतमश्नुते श्री अर्जुन वाच क्वैर लिंगै स्त्रीनो गुणान एतानो अतीतो भवति प्रभु से अर्जुन वाच क्वैर लिंगै स्त्रीनो गुणान एतानो अतीतो भवति प्रभु किमाचारः कथञ्चैतां स्त्रीनो गुणानो अतिवर्तते से भगवान वाच प्रकाशं च प्रवृत्तिं च मोहमेव च पांडव न देष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति उदासीनो बदासीनो गुणैर्जो
न विचल्लते गुणावर्तन्तो इति एव जो अवतिष्ठति नेङ्गते समो दुःख सुखः षष्ठः समो लोष्टास्म काञ्चनः तुल्य प्रिया प्रियो धीरः स्तुल्यो निन्दात्मो संस्तुतिः मानापमानयोः स्तुल्यः स्तुल्यो मृत्वारि पक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मांच जो अव्याभिचारेण भक्तियोगेन सेवते सगुणानो समतित्वैतानो ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठा अहम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयो विभागयोगो नाम चतुर्दशोऽध्यायः समाप्तः। अथो श्रीमद्भगवद्गीतासु उपनिषत्सु पञ्चोदशोऽध्यायः प्रारम्भः। श्रीपुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलम् अधः स्वाखम् असत्यं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं पश्चिताश्च शाखा गुणप्रवृद्धा विषयो प्रबालः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके अधश्च ऊर्ध्वं पश्चिताश्च शाखा गुणप्रवृद्धा विषयो प्रबालः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपम् अस्येह तथोपलभ्यते नान्तो न चादीर्न च सम्प्रतिष्ठा असत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेण छित्त्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्दं पुरुषं प्रपद्ये यतो प्रवृत्ति पश्चिता पुराणि निर्माणो मोहाजितो सङ्गदोषा आधत्तो नित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्तः सुखदुःखो सङ्गैर्गच्छन्ति अमूढः पदमव्ययं तत् न तद्भासति सूर्यो न शशङ्को न पावकः यद्गत्वा न निवर्तन्ति तद्ध्यामो परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनोषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद् अवाप्नोति यच्चापि उत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्ध्यान् निवासयत् श्रोत्रं चक्षुः स्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठायो मनश्चायं विषयानुपोसेवते उत्क्रामन्तम् स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः।
jatanto yoginas chainam pashyanti atmani avasthitam jatanto yopi akritatmano nainam pashyanti achetasaha jadaditya gatam teyo jagad bhasayati akhilam jachandramasi jachagno tatteyo vidhi mamakam gama visocha bhutani dharayami aham ojasa pushnami chaushadhihi sarvaha somo bhutva rasatmakaha aham vaishvanara bhutva praninam dehomasritaha pranaprano samayuktaha pachami anyam chaturvidham sarvasachaham hridisannivishto mattah sritir jnanam apohanancho vedascha sarvairahameva vidyo vedanto krit veda videvachaham dau imo purushau loke kharaschaksharaivacha kharah sarvani bhutani kutasto akshara ucchate uttamah purushastu anyah paramatmeti udahritah jo lokotrayamavisho vibhorti abhayo isvarah yasmat kharam atito aham aksharat opichottamah tato asmi loke vede cha pratitah purushottamah jo mam evam asammudho janati purushottamam sa sarva vid bhajati mam sarva bhavena bharata iti guhyatamam shastram idam uktam mayanaga etat buddhva buddhimano sat kritokritascha bharata Om Tat Sat Iti Simad Bhagavad Gitasu Upanishatsu Brahma Vidyayam Yogo Shastri Sikrishna Arjuna Sangvade Purushottamo Yogo Namo Panchodaso Dhyayah Samaptah Ato Simad Bhagavad Gitasu Upanishatsu Sharasho Odhyayah Pranambah Daivasura Sampad Vibhaga Yogah Sri Bhagavan Vacha Abhayam Satyo Sangshuddhir Jnana Yoga Vyavasthitihi Abhayam Satyo Sangshuddhir Jnana Yoga Vyavasthitihi Danam Damascha Yajyascha Shaddhayastapo Arjavam Ahimsa Satyam Akrodhas Tyagah Santi Rapaishunam Daya Bhuteshu Alolupatam Mardavam Hrir Achapalam Teyah Khyamadhritihi Saucham Adroho Nati Manita Teyah Khyamadhritihi Saucham Adroho Nati Manita Bhavanti Sampadam Daivim Abhiyatasso Bharato Dambhodarpo Abhimanascho Krodaha Parusho Mevacha Ajnanam Chabhiyatasso Partho Sampadam Asurim Daivi Sampad Vimokshayo Nibhagnayo asurimata ma suchaha sampadam daivim avhiyato asi pandava dau bhuto sargau loke asmin daivo asuro evacha daivo vistarashah prakta asuram partho mesrano pravrittincha nivrittincha Janano vidurasuraha na saucham na pichacharo na satyam te subiddhati
असत्यम अप्रतिष्ठम ते जगदाहुरनीश्वरम अपरस्पर संभूतम किमन्यत कामहैतुकम एताम दृष्टिम अवस्तभ्यो नष्टात्मनो अल्पो बुद्धयोः एताम दृष्टिम अवस्तभ्यो नष्टात्मनो अल्पो बुद्धयोः प्रभवन्ति उग्रो कर्माणः खयायो जगतो अहितः कामम आश्रित्तो दुष्पुरम दम्भो मानो मदान्यतः मोहात् गृहीत्वा सत् ग्रहानो प्रवर्तन्ते अशुचिव्रतः कामम आश्रित्तो दुष्पुरम दम्भो मानो मदान्यतः मोहात् गृहीत्वा सत् ग्रहानो प्रवर्तन्ते अशुचिव्रतः चिंताम अपरिम्यांच प्रलयांताम उपास्यतः चिंताम अपरिम्यांच प्रलयांताम उपास्यतः कामोपो भोगो परमा एतावत् इति निश्चितः आसापासो शतिर्बध्या कामक्रोधो परायणः इहंते कामो भोगार्थम अन्नयेन अर्थो संचयान् इदम् अद्दो मया लब्धम् इमं प्राप्से मनोरथम् इदम् अस्ति इदम् ओपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर् हनिष्ये च पराण अपि ईश्वर अहम् अहम् भोगी सिद्धो अहम बलवान सुखी आड्डो अभिजनो वानस्मि को अन्नो अस्ति सदृशो मया जक्षे दशामि मोदिश्य इति अज्ञानो विमोहितः अनेको चित्तो विभ्रांता मोहजाल समावृतः प्रसक्तः कामभोगेषु पतन्ति नरकेयसूचौ आत्मो संभावितः स्तब्धा धनो मानो मदान्यतः जजन्ति नामो योग्यैस्ते दम्भेन विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधञ्च संस्कृतः ममात्मो परो देहेषु प्रदिशन्तो अभ्यसूयकः तानो अहम् द्विशतः क्रूरानो संसारेषु नराधमानो क्षिपामि अजस्रम् अशुभान असूरेषु एव जोनिषु आसूरिं जनिमापन्या मूढा जन्मनि जन्मनि माम् अप्राप्यैव कौन्तेयो ततो यान्ति अधमां गतिं त्रिविधम् नरकश्चेदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादि तत्त्रयं त्यजेत् एतैर्विमुक्तः कुन्तेयो तमो दारुः स्त्रीभिर्नरः आचरत्यात्मनः श्रेयः स्ततो याति परां गतिम् यः शास्त्रो विधिमुत्सृज्य वर्तते कामोचारतः न स सिद्धिम् अवाप्नोति न सुखम् न परां गतिम् तस्मात् शास्त्र प्रमाणं ते कार्यकार्य व्यवस्थितौ ज्ञात्या शास्त्रो विधिनोक्त्यम् कर्म कर्तुम् इहार्हसि ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभाग योगो नाम सरसोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु सप्तदशोऽध्यायः प्रारम्भः श्रद्धात्रयो विभाग योगः अर्जुनवाच श्री अर्जुनवाच
जे शास्त्र विधिम उत्सृज्य जजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्यमहो रजस्तमः। शिव भगवान उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्त्विकी राजसी चैव तामसीश्चेति त्वां शृणु। सत्यानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयम पुरुषो जो जो यत्श्रद्धो स एव स सत्यानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयम पुरुषो जो यत्श्रद्धो स एव स जजन्ति सत्तिका देवानो जक्षो रक्षांसी राजसः प्रेतानो भूतो गणांश्चान्ने जजन्ति तमसायनः अशास्त्रो विहितं घोरं तपन्ति ये तपोजनः दम्भ्याहंकार संयुक्तः कामो राग बलान्वितः कर्षयन्तः शरीरस्थं भूतग्रामं अचेतसः मां चैवान्तः शरीरस्थं तानो विद्यासूरो निश्चयानो आहारस्तोऽपि सर्वस्यो त्रिविधो भवति प्रियः यज्ञः स्तपोस्तथा दानं तेषां भेदम् इमं शृणु। आयुः सत्तु बलारोग्यो सुखप्रीति विवर्धनः रस्या स्निग्धा स्थिरा हृद्या आहारः सत्तिको प्रियः कट्वाम्लो लवनाति उष्णो तीक्ष्णो रुक्षो विदाहीनः आहारा राजसश्रेष्ठा दुःखो शोकामयोप्रदः यातो यामं गतो रसं पूति पर्युषितञ्च यत् उच्छिष्टमोऽपि चामेध्यं भोजनं तमसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विदिष्टो जयते ज्येष्ठव्यमेवेति मनः समाधायो ससात्त्विकः। अभिसन्धायो तु फलं दम्भ्यार्थम् उपि चैव यत् इज्जति भरतश्रेष्ठो त्वं यज्ञं विद्धि राजसं विधिहीनम् असृष्टान्नं मन्त्रोहीनम् अदक्षिणं श्रद्धा विरोहितं यज्ञं तामसं परिचक्षति। देवोद्विजो गुरुप्राज्ञो पूजनं शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियोहितञ्च यत् श्रद्धायाभ्यासन्नञ्चैव वाङ्मयं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियोहितञ्च यत् श्रद्धायाभ्यासनञ्चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौमत्वं मौनमात्मविनिग्रहः भावो संशुद्धिरिति एतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपःस्तत्त्रिविधं नरै अफलाकाङ्क्षिभिर्युक्तै सत्तिकं परिचक्षति। सत्कारं मानपूयार्थं तपोदम्भेन चैव यत् क्रियते तद् इहो प्रक्त्यं राजसं चलम् अध्रुवं मूढग्राह्येणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसं उदाहितं दातव्यम् इति यद्दानं दीयते अनुपोकारिणे देशे काले च पत्रे च तद्ज्ञानं सत्तिकं सितं दातव्यम् इति यद्ज्ञानं दीयते अनुपोकारिणे देशे काले च पत्रे
तद्ज्ञानं सत्तिकं श्रुतं यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्ज्ञानं राजसं श्रुतं अदेशो काले यद्ज्ञानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातम् तत्तामसम् उदाहितम् ॐ तत्सत् इति निर्देशो ब्रह्मणस्त्रिविदाश्रितः ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा ॐ तत्सत् इति निर्देशो ब्रह्मणस्त्रिविदाश्रितः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहितः पुरा तस्माद् ओम इति उदाहृतो यज्ञज्ञान तपः क्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनं तदिति अनभिसन्धायो फलं यज्ञ तपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकांक्षिभिः तद इति अनभिसन्धायो फलं यज्ञो तपः क्रियाः दानो क्रियाश्च विविधाः क्रियन्ते मोक्षकांक्षिभिः सद्भावे सदुभावे च सद् इति एतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्शब्दः पार्थ युज्यते सद्भावे सदुभावे च सद् इति एतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्शब्द पार्थो युज्यते यज्ञे तपसि दाने च स्थितिः सद् इति चोच्यते कर्म चैव तद् अर्थीयं सद् इति एवाभिधीयते अश्रद्धया हूतं दत्यं तपः स्तप्तं कृतञ्च यत् असत् इति उच्यते पार्थ न च तत् प्रेतो न इह ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगो शास्त्रे श्रीकृष्णार्जुन संवादे शोद्धात्रयो विभाग योग नामो सप्तोदशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु अष्टादशोऽध्यायः प्रारम्भः मोक्षोसन्न्यासयोगः श्री अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशी निषूदनो श्री भगवान् उवाच कामानं कर्मणान्यासं सन्न्यासं कवयो विदुः सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषोवद् इति एके कर्मप्राहुर्मनीषिणः यज्ञज्ञानोत्तपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्रो त्यागे भरतो सत्तमो त्यागो हि पुरुषो व्याघ्रो त्रिविधः सम्प्रकृतितः यज्ञज्ञानो तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोद्यानं तपश्चैव पावनानि मनीषिणम् एतानि योऽपि तु कर्माणि संयम त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थो निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्म नो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखम् इति एव यत्कर्म कायोक्लेशो भयात्तजेत्
सकृत्वा राजसं त्यागम नैव त्याग फलम लभेत कार्यम इति एव यत् कर्म नियतम क्रियते अर्जुन संयम त्यक्त्वा फलं चैव सत्यागः स्वात्तिकमतः न देष्टि अकुशलं कर्म कुशले नानुसज्जते त्यागी सत्यो समाविष्टो मेधावी छिन्न संशयः न हि देहो भृता सख्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्म फलत्यागी सत्यागी इति अभिधीयते अनिष्टमिष्टं मिश्रञ्च त्रिविधं कर्मणः फलं भवति अत्यागीनां प्रेत्यो न तु संन्यासीनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्ध हि सर्वो कर्मणाम् अधिष्ठानं तथा कर्ता करणञ्च पृथग्विधं विविधाश्च पृथक्चेष्टा दैवं चैवात्रो पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारोभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु य पश्यति अकृतबुद्धित्वात् सपश्यति दुर्मतिः यस्यो नाहङ्कृतो भावो बुद्धिर्यस्यो न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं गेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिधैवो गुणभेदतः प्रच्यते गुणो संख्यानि यथावत् श्रृणु तानियोऽपि सर्वभूतेषु जेनैकं भावम् अव्ययोमिक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथकत्वेन तु तज्ज्ञानं नानाभावानो पृथग्विधानो वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्ण वदेकस्मिन् कार्ये स्वक्तम् अहेतुकम् अतत्त्वार्थवत् अल्पञ्च तत्तामसम् उदाहितम् नियतं सङ्गोरहितम् अरागद्वेषतः कृतम् अफलोप्रेप्सुणा कर्म यत्तत् सत्त्विकमुच्यते यस्तु कामेप्सु न कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसम् उदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्षो च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तो सङ्गो अनहङ्वादी धृत्युत्साहो समन्वितः सिद्धि असिद्धो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फले सूर लुब्धो हिंसात्मक असुचि हर्षो शोकान्वितः कर्ता राजसः परिकीर्तितः रागी कर्म फलेप्सूर लुब्धो हिंसात्मक असुचिः हर्षो शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकीतः स्तब्धः षठो नैष्कृति
को अलसः अयुक्तः प्राकृतः स्तब्धः षठो नैष्कृतिक अलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतश्चैव गुणतस्त्रिविधं शृणु प्रच्योमानं अशेषेण पृथकत्वेन धनञ्जयो प्रवृत्तिंच निवृत्तिंच कार्याकार्ये भयाभये बन्ध्यं मोक्षञ्च या वेत्ति बुद्धिः सा पार्थो सात्त्विकी जया धर्मम् अधर्मञ्च कार्यञ्च कार्यमेव च अयोथावत् प्रजानाति बुद्धिः सा पार्थो राजसी अधर्मं धर्मम् इति या मन्नति तमसावृता सर्वार्थानो विपरीतांश्च बुद्धिः सा पार्थो तामसी धृत्ता जया धारयति मनः प्राणेन्द्रियक्रियः योगेन व्याभिचारिणा धृतिः सा पार्थो सात्त्विकी जया तु धर्मकामार्थानो धृत्वा धारयति अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थो राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थो तामसी सुखं तु इदानीं त्रिविधं श्रीनु मे भरतर्षभ अभ्यासाद् रमति यत्रो दुःख्यान्तञ्च निगच्छति यत्तद् अग्रे विषमिव परिणामे अमृतोपमं तत्सुखं सात्त्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगाद् यत्तद् अग्रे अमृतोपमं परिणामे विषमिव तत्सुखं राजसंसृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्यो प्रमादथ्यं तत्तामसम् उदाहितं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्यं प्रकृतिजैर्मुक्तं यदेभिः सात्त्रिभिर्गुणैः ब्राह्मण क्षत्रियो वीशां शूद्रानाञ्च परन्तप कर्माणि प्रविभक्तानि स्वभावो प्रभवैर्गुणैः समो दमः तपो शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमस्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजधितिर्दाक्ष्यं युद्धे चापि अपलायनं दानं ईश्वरभावञ्च खत्रं कर्म स्वभावजं कृषि गौरक्षो वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रस्वापि स्वभावजं स्वे स्वे कर्मणि अविरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तत्सृणु यतः प्रवृत्तिर्भूतानां जेनो सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च सिद्धिं विन्दति मानव यतः प्रवृत्तिर्भूतानां जेनो सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च सिद्धिं विन्दति मानवः श्रेयानो सधर्मविगुणः परधर्मात् सानुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्विषम् सहजं कर्म कौन्तेयो सदोषम् ओपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः असक्तबुद्धिः सर्वत्र जीतात्मा विगतस्प्रियः नैष्कर्मसिद्धिं परमां
सन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोधमे समासेन्नैव कौन्तेयो निष्ठा ज्ञानस्सो यापरा बुद्ध्या विशुद्धया युक्तो धृत्वात्मनं नियम्मच शब्दादीन विषयांस्त्यक्त्वा रागदेशो बुदस्स विविक्तो सेवी लघ्वासी यतो वाक्कायमानसः ध्यानयोग परो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्यो निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मम अभिजानाति जावानो यश्चास्मि तत्ततः ततो मम तत्त्वतो ज्ञात्वा विशत्वे तदनन्तरं सर्वकर्माणि अपि सदा कुर्वानो मद्व्यपाश्रयोः मत्प्रसादाद् अवाप्नोति शाश्वतं पदमाभयम् चेतसा सर्वकर्माणि मयि संन्यासो मत्परः बुद्धियोगम् उपाश्रित्तो मच्चित्तः सततं भवो मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्तरिष्यसि अथो चित्तम् अहंकारात् न स्रस्योषि विनक्षसि यदहंकारम् आश्रित्त न यत्सो इति मन्नसि मिथ्वैष व्यवसायास्ते प्रकृतिस्त्वं निजक्षति स्वभावोज्येन कौन्तेयो निबद्धसेन कर्मणा कर्तुं नेच्छसि यत् मोहात् करिष्यसि अवशोऽपि तत् ईश्वरः सर्वभूतानां हृद्यसे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि जन्तारूढानि मायया तमेव शरणं गच्छो सर्वभावेन भारतो तत्प्रसादात् परां शान्तिं स्थानं प्राप्सोऽसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्याद्गुह्यतरं मया विमिश्रै तत् अशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टयोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतीयाने प्रियो योऽसि मे सर्वधर्मान् परित्यज्यो मामेकं शरणं व्रजो अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्कायो न भक्तायो कदाचनो न चाशुश्रुवे वाच्यं न च मां जो अभ्यसूयति ज इमं परमं गुह्यं मद्भक्तेषु अभिदास्यति भक्तिं मयि परं कृत्वा मामे वैश्यति असंशयः न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्नः प्रियोत्तरो भुवि अध्येष्यति च य इमं धर्मं संवादम् अवयोः ज्ञानो योग्येन तेनाहम् इष्टः स्वम् इति मे मतिः श्रद्धावान् अनुसृयस्य शृण्वादोऽपि जो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कचिद् एतत् श्रुतं पार्थो तयैकाग्रेण चेतसा
क्वचिद अज्ञान संमोहो प्रणष्टस्ते धनंजयो श्री अर्जुन वाचो नष्टो मोहो श्रुतिर्लब्ध्या तत्प्रसादात् मयाच्युतो स्थितो यस्मि गतो संदेहो करिष्ये वचनं तवो। संजय वाचो इति अहम् वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् अश्रौषाद् अद्भुतं रोमहर्षणं व्यासो प्रसादात् श्रुतवानेतत् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतुः स्वयं राजन् संसृत्तो संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहु तच्च संसृत्तो रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्रो योगेश्वरो कृष्ण यत्रो पार्थो धनुद्धरः तत्रो श्रीर्विजयो भूतिर्ध्रुवानितिर्मतिर्मम। ओम तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्री श्रीकृष्णार्जुन संवादे मोक्षो संन्यास योग नाम अष्टादशोऽध्यायः समाप्तः। अथो श्रीमद्भगवद्गीता महात्म्यम् गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमानो विष्णुः पदम् अवाप्नोति भयो शोकादिवर्जितः। गीतायध्यायनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलोनिर्मोचनं पुंसां जलस्नानं दिने दिने सकित् गीताम्बुसिस्नानं संसारमलनाशनं गीता सुगीता कर्तव्या किमन्नैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखो पद्माद् विनिसृता। भारतामृतसर्वस्यं विष्णुर्वक्ताद् विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्मो न विद्वते। सर्वोपनिषदि गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीरभोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकीपुत्र गीतं एको देवो देवकीपुत्र एव। एको मन्त्रहस्तस्य नामानि जानी कर्माप्येकं तस्यो देवस्य सेवा। एकं शास्त्रं देवकीपुत्र गीतं एको देवो देवकीपुत्र एव। एको मन्त्रहस्तस्य नामानि जानी कर्माप्येकं तस्य देवस्य सेवा।